पुस्तकालय योग सिद्धि एकम अजुनेन्यथ निरस्तयुगे पाश्चात्यजगति विशेषतस्मिन् शतके बहवः युगव्यवस्थाः लोकप्रियाः भवन् परन्तु तेषु कस्यापि योगस्य सिद्धिः वस्तुतः न पाठिता। भगवद्गीतायां श्रीकृष्णः साक्षात् अर्जुनन् योगसिद्धिम् उपदिशति। यदि वयं वस्तुतः योगव्यवस्थायाः सिद्धौ भागं ग्रहीतुम् इच्छामः तर्हि भगवद्गीतायाः परमपुरुषस्य प्रामाणिकवाक्यानि प्राप्नुमः। योगसिद्धिः युद्धक्षेत्रस्य मध्ये उपदिष्टा इति अवश्यं विलक्षणम्। अर्जुनस्य भ्रातृहत्या युद्धे प्रवृत्तेः पूर्वमेव अर्जुनाय योद्धाय उपदिष्टम् आसीत्। भावात् अर्जुनः चिन्तयति स्म किमर्थं स्वबन्धुभिः सह युद्धं कर्तव्यमिति। स युद्धाभिलाषः अर्जुनस्य मायायाः कारणात् आसीत्। तस्य मायासे उन्मूलनार्थमेव श्रीकृष्णः तस्मै भगवद्गीताम् अब्रवीत्। भगवद्गीतायां कथ्यमानस्य कालः कियत् अल्पः भवतीति कल्पयितुं शक्यते। उभयतः सर्वे योद्धाः युद्धाय सज्जाः सन् अतः खलु अत्यल्पः समयः आसीत् अत्यन्तं 1 घण्टा। अस्मिन् 1 घण्टे समस्तं भगवद्गीता चर्चा कृता। श्रीकृष्णः सर्वयोगव्यवस्थानां सिद्धिं स्वमित्राय अर्जुनाय निरूपितवान्। अस्य महाप्रवचनस्य अन्ते अर्जुनः संशयं त्यक्त्वा युद्धं कृतवान्। तथापि प्रवचनान्तर्गतं यदा अर्जुनेन योगस्य ध्यानतन्त्रस्य व्याख्यानं श्रुतं कथं उपविष्टव्यं, कथं शरीरं ऋजुं धारितव्यं, कथं नेत्राणि अर्धनिमीलितानि भवितव्यानि, कथं नासिकाग्रं विना विमुखं दृष्टिपातं कर्तव्यमिति एकस्य ध्यानम्। एतत् सर्वं विविक्तस्थाने एकः एव सञ्चालितः सः वदत् मधुसूदन त्वया संक्षेपेण युगव्यवस्था अव्यावहारिको सह्यश्च प्रतीयते मनः चञ्चलमस्थिरमिति। बीजी 6.33 एतत् महत्त्वपूर्णम् अस्ति। अस्माभिः सर्वदा स्मर्तव्यं यत् वयं भौतिकपरिस्थितौ स्मः यत्र प्रतिक्षणम् अस्माकं मनः आन्दोलनस्य अधीनः भवति। वस्तुतः वयम् अतीव आरामदायके परिस्थितौ न स्मः। वयं सर्वदा चिन्तयामः यत् अस्माकं स्थितिं परिवर्त्य वयम् अस्माकं मानसिकम् आन्दोलनं पारयिष्यामः। तथा च वयं सर्वदा चिन्तयामः यत् यदा वयं कस्मिंश्चित् बिन्दुं प्राप्नुमः तदा सर्वे मानसिकाः आन्दोलनानि अन्तर्धानं भविष्यन्ति किन्तु वयं चिन्ताविहीनाः भवितुं न शक्नुमः इति भौतिकजगत्स्वभावैव। अस्माकं दुविधा अस्ति यत् वयं सर्वदा अस्माकं समस्यानां समाधानं कर्तुं प्रयत्नशीलाः स्मः। परन्तु एतत् ब्रह्माण्डमे तावत् परिकल्पितम् अस्ति यत् एते समाधानाः कदापि न आगच्छन्ति। न वञ्चकः अतीव निष्कपटः मुक्तः च भूत्वा अर्जुनः कृष्णं वदति यत् तेन यत् युगव्यवस्था वर्णिता तस्य निष्पादनं न सम्भवति। कृष्णं प्रतिवदन् अर्जुनः मधुसूदनः इति सम्बोध्यते इति महत्त्वपूर्णं। भगवतः मधुसूदनता इति सूचयति। ईश्वरस्य नामानि असङ्ख्यानि इति उल्लेखनीयन्यतः सः प्रायः तस्य कर्मणानुसारं नामकरणं भवति। ननु ईश्वरस्य असङ्ख्यनामानि सन्ति यतः तस्य असङ्ख्यक्रियाः सन्ति। वयं केवलं ईश्वरस्य भागाः एव स्मः। बाल्यकालात् अधुना यावत् वयं कति कार्याणि कृतवन्तः इति स्मर्तुमपि न शक्नुमः। अनादिः ईश्वरः असीमः। तस्य कर्मणां व्यक्सीमत्वात् तस्य सीमनामानि सन्ति येषु कृष्णः मुख्यः अस्ति। अतस्मादर्जुनः मधुसूदनमिति वदति यदा कृष्णस्य मित्रत्वेन साक्षात् कृष्णेति सम्बोधितुं शक्नोति स्म। उत्तरम् अस्ति यत् अर्जुनः स्वस्य मनः मधुरादिं सुरवत् मन्यते। यदि कृष्णस्य मनसाख्यस्य राक्षसस्य वधः सम्भवः स्यात् तर्हि अर्जुनः योगसिद्धिं प्राप्तुं समर्थः स्यात्। अस्मात् मधुना राक्षसात् मम मनः बहु बलवत्तरम् इति अर्जुनः वदति। कृपया यदि त्वं तन्हन्तुं शक्नोषि तर्हि मम एतस्य योगस्य निष्पादनं सम्भवति। अर्जुनसदृशस्य महापुरुषस्यापि मनः सदा व्याकुलं भवति। यथा अर्जुनः स्वयमेव वदति मनो हि चञ्चलं क्षोभं हठन् बहुबलं च कृष्ण तस्य वशीकरणं वा तस्य नियन्त्रणात् कठिनतरं दृश्यते। भा 6.34-2
एतत् खलु तथ्यन्यत् मन अस्मात् सर्वदा तत्र गच्छतु एतत् कुरु तत्कुरु इति वदति सदा अस्मान् कस्य मार्गस्य गमनम् इति वदति। एवं योगेन्द्रव्यञ्च व्याकुलचित्तस्य नियन्त्रणम् ध्यानयोग व्यवस्थाया परमात्मने केन्द्रीकृत्य मनः नियन्त्रितं भवति तदेव योगस्य समग्रं प्रयोजनम्। परन्तु अर्जुनः वदति यत् एतस्य मनसः नियन्त्रणं वायुप्रवाहनिरोधात् कठिनतरम् अस्ति। कल्पयितुं शक्यते यत् कश्चन पुरुषः बाहून् प्रसारयन् तूफानं निवारयितुं प्रयते कि अर्जुनस्य मनः नियन्त्रणार्थं पर्याप्तयोग्यता नास्ति इति कल्पनीयम्। वास्तविकं तथ्यं तु अस्ति यत् अर्जुनस्य अपारं योग्यतां वयम् अवगन्तुं न शक्नुमः, किन्तु सः भगवतः व्यक्तिगतः मित्रः आसीत्। इदम् अत्यन्तम् उन्नतं पदं यत् महता योग्यतां विना सर्वथा प्राप्तुं न शक्यते। अस्य अतिरिक्तम् अर्जुनः महान् योद्धा प्रशासकः च इति प्रसिद्धः आसीत्। सः तादृशः बुद्धिमान् आसीत् यत् सः भगवद्गीता 1 घण्टे एव अवगन्तुं शक्नोति स्म। यदा तु वर्तमानकाले महान् विद्वांसः आयुष्ये क्रमेणापि अवगन्तुं न शक्नुवन्ति। तथापि अर्जुनः चिन्तयति स्म यत् मनसः नियन्त्रणं केवलं तस्य कृतेन सम्भवमिति। तर्हि प्रवृद्धयुगे अर्जुनाय यत् असम्भवम् आसीत् तत् अस्मिन् क्षीणयुगे अस्माकं कृते सम्भवमिति कल्पनीयम्। अर्जुनवर्गे वयं क्षणमपि न चिन्तयेम, वयं सहस्रगुणहीनाः स्मः। अपि च अर्जुनस्य कदापि योगव्यवस्थायाः निष्पादनस्य अभिलेखः नास्ति। तथापि भगवद्गीता बोधयोग्यः एकमात्रः पुरुषः कृष्णेन स्तुतः अर्जुनः। अर्जुनस्य महती योग्यता का आसीत्। श्रीकृष्णः कथयति यत् त्वं मम भक्तः, त्वं मम अतीव प्रियः मित्रमिति। एतां योग्यतां प्राप्य अपि अर्जुनः श्रीकृष्णेन वर्णितस्य ध्यानयोगस्य निष्पादनं कर्तुं न अस्वीकृतवान्। तर्हि किं निष्कर्षं कर्तव्यम्? किं मनसः कदापि नियन्त्रितत्वं निराशं कर्तव्यम्? न नियन्त्रितुं शक्यते। प्रक्रिया च एषा कृष्णचैतन्यं। मनः कृष्णे सदा निहितं भवितुमर्हति। यावद् मनः कृष्णे लीनं भवति तावत् योगसिद्धिमाप्तम्। इदानीं यदा श्रीमद्भागवतं गच्छामः तदा द्वादशकान्ते शुकदेवं महाराज परीक्षितं कथयति स्म यत् स्वर्णयुगे सत्ययुगे जनाः शतसहस्राणि वर्षाणि यावत् जीवन्ति स्म। तस्मिन् काले च उन्नतजीवाः तावत् कालं यावत् जीवितवान्। एतत् युगस्य ध्यानव्यवस्था निष्पादितुं शक्यते स्म। सत्ययुगे तु अनेन ध्यानेन, तदनन्तरयुगे च त्रेतायुगे महायज्ञः, परयुगे च मन्दिरपूजनेन द्वापरयुगं यत् सिद्धं स्यात् तत् सिद्धं स्यात्। वर्तमानकाले अस्मिन् कलियुगे केवलं ईश्वरस्य हरिकीर्तनस्य हरे कृष्णस्य नाम जपेन। अतः प्रामाणिकस्रोतेभ्यः वयं ज्ञास्यामः यत् हरे कृष्णस्य कृष्ण कृष्णस्य हरे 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 रामस्य राम रामस्य हरे हरेः च जपः अस्य युगस्य कृते योगसिद्धेः मूर्तरूपः अस्ति। अद्य अस्माकं 50-60 वा वर्षाणि जीवितुं महती कष्टानि सन्ति। 84 वा वर्षस्थं वा नरः परमं जीवेत्। तत्रिक्तं इति संक्षिप्तवर्षाः सर्वदा चिन्तापूर्णाः भवन्ति। युद्धव्याधिदुर्भिक्षादिभ्यः तावता विकारपरिस्थित्याः कष्टैः परिपूर्णाः भवन्ति। वयम् अपि न बहु बुद्धिमन्तः, तत्स्य वयं दुर्भाग्याः। एतानि कलियुगे वसन्तः पुरुषस्य अवनत्ययुगम्। अतः सम्यक् वदतः कृष्णेन वर्णितस्य अस्मिन् ध्यानयोगव्यवस्थायां वयं कदापि सफलता प्राप्तुं न शक्नुमः। अत्यन्तं वयं केवलं अस्याः व्यवस्थायाः किञ्चित् छद्मनुकूलेन एव स्वस्य व्यक्तिगतं सङ्कल्पं शक्नुमः। एवं जनाः जिम्नास्टिक् व्यायामेषु, गभीरश्वासेषु च केषुचित् वर्गेषु गन्तुं धनं ददति। यदि ते मन्यन्ते यत् ते कतिपयवर्षेभ्यः आयुः दीर्घं कर्तुं वा उत्तमं यौनजीवनं वा आनन्दयितुं शक्नुवन्ति तर्हि ते प्रसन्नाः भवन्ति। परन्तु अस्माभिः अवश्यमेव अवगन्तव्यं यत् एषा वास्तविकयुगव्यवस्था नास्ति। अस्मिन् युगे सा ध्यानतन्त्रं सम्यक् निष्पादयितुं न शक्यते। अपि तु तस्य व्यवस्थायाः सर्वाणि सिद्धयः भक्तियोगेन
कृष्ण चैतन्यस्य उदात्त प्रक्रियायाः विशेषतः मन्त्रयुगस्य हरे कृष्णस्य जपद्वारा श्रीकृष्णस्य महिमाचरणस्य माध्यमेन साक्षात्कर्तुं शक्यन्ते। वैदिकशास्त्रेषु प्रशस्यते चैतन्यं महाप्रभु प्रभृतिभिः महदधिकार है। ननु भगवद्गीता महात्मा महात्मनः सदा भगवतः महिमा जपन्ति इति घोष्यति। यदि वैदिक साहित्य दृष्ट्या भगवद्गीता दृष्ट्या महान अधिकारिणा च दृष्ट्या महात्मा भवितुम् इच्छति तर्हि कृष्ण चैतन्यस्य हरे कृष्णस्य च एता प्रक्रिया स्वीकुर्यात्। परंतु यदि वयं पद्मस्थाने अतिवृजुः उपविश्य किञ्चित् प्रकारेण समाधि गत्वा ध्यान प्रदर्शनं कृत्वा सन्तुष्टाः स्मः तर्हि तत् भिन्नं, परन्तु अस्माभिः अवगन्तव्यन्यत् एतादृशानाशोबोचर प्रदर्शनानां योगस्य वास्तविकसिद्ध्या सह किमपि सम्बन्धः नास्ति। भौतिकरोगैः कृत्रिमौषधेन न चिकित्स्यते। अस्माभिः कृष्णात् एव वास्तविकां चिकित्सां ग्रहीतव्यम्। द्वितीय भक्ति में कार्य के रूप में योगे तावता योगिना नामानि वयं श्रुतवन्तः, परन्तु भगवद्गीतायां कृष्णाय कथ्यते यत् पूर्णतया मयि आत्मसमर्पणं कृतवान् सैव वास्तविकः योगी इति। सन्न्यासस्य योगस्य च भेदः नास्ति इति कृष्णे। यत् सन्न्यासः कथ्यते तत्योगः परमेन सह आत्मनः सम्बन्धः वा न हि कश्चित् योगी भवितुमर्हति यावत् इन्द्रियतृप्तिकामं न परित्यजति। भक्त 6.2 भगवद्गीतायां योगस्य मूलभूताः त्रयः प्रकाराः परिभाष्यताः सन्ति कर्मयोगः, ज्ञानयोगः, भक्तियोगः च। योगव्यवस्था सोपानोपमा भवेयुः। कश्चित् प्रथमपदे, कश्चित् अर्धमार्गे, कश्चित् शीर्षपदे वा स्यात्। कर्मयोगी ज्ञानयोगी इत्यादयः सर्वेषु सति भगवतः सेवा समाना एव भवति, केवलानूर्ध्वता भेदः एव। एवं श्रीकृष्णः अर्जुनाय वदति यत् त्यागाय सन्न्यासः योगाय च समानः इति अवगन्तव्यः यत् कामेन्द्रियतृप्तिविमुक्तः योगी न सन्न्यासी भवितुम् अर्हति। केचन योगिनः लाभाय योगं कुर्वन्ति, किन्तु स वास्तविकः योगः नास्ति। सर्वं भगवतः सेवाया नियोजितं भवितुमर्हति। साधारण कार्य कर्ता वा सन्न्यासी वा योगी वा दार्शनिकत्वेन वा यत् किमपि कुर्मः तत् कृष्ण चैतन्ये एव कर्तव्यम्। यदा वयं कृष्ण सेवा विचारे लीनाः भवेम तस्मिन् चैतन्ये च वयं वास्तविकाः सन्न्यासीः वास्तविकयोगिनः च भवितुम् अर्हति। ये युगव्यवस्थायाः सोपानं प्रथमं सोपानं गृह्णन्ति तेषां कृते कार्यम् अस्ति। न चिन्तयेत् युगारम्भात् एव कार्यं त्यजेत्। भगवद्गीतायां कृष्णः अर्जुनं योगीत्वं याचते, परन्तु सः तन्युद्धं विरमतु इति कदापि न वदति। तद्विपरीतम् एव। अवश्यं कथं योगी युगपत् इति पृच्छति। अस्माकं योगाभ्यासस्य अवधारणा अस्ति यत् अतिवृजुः उपविश्य पादोल्लङ्घित अर्धनिमीलितनेत्रौ नासिकाग्रं प्रेक्षमाणाय एकान्तस्थाने एवं एकाग्रता च स्थाप्य महतः कथं कृष्णः अर्जुनं योगी भवितुं तत्सह कालं घोरगृहयुद्धे भागं ग्रहीतुं च याचते। तदेव भगवद्गीता रहस्यं योद्धा स्थातुं शक्यते। तत्सह कालं परोच योगी परमसन्न्यासी भवितुमर्हति। कथने तत् सम्भवति? कृष्ण चैतन्ये। केवलं कृष्णाय युद्धं कर्तव्यं, कृष्णाय कार्यं कर्तव्यं, कृष्णाय भोजनं कर्तुं, कृष्णाय निद्रा कर्तुं, सर्वाणि कार्याणि कृष्णाय समर्पयितुं च भवति। एवं परं योगी सन्न्यासी परा भवेत्। तदेव रहस्यम्। भगवद्गीतायाः 6 अध्याये श्रीकृष्णः अर्जुनं ध्यानयोगं कथं कर्तव्यमिति उपदिशति, परन्तु अर्जुनः एतत् अतिदुष्करम् इति तिरस्कुर्वति। कथं तर्हि अर्जुनः महायोगी मतः? यद्यपि कृष्णः अर्जुनं ध्यानतन्त्रं तिरस्कुर्वति इति दृष्टवान् तथापि सः अर्जुनं परमयोगी इति घोषितवान्। नित्यत्वं सर्वदा मा चिन्तयसि इति। कृष्णचिन्तनं सर्वेषां योगव्यवस्थानां सारं भवति। हठकर्म ज्ञानं भक्ति वा अन्यस्य योगस्य यज्ञस्य वा दानस्य वा आध्यात्मिक साक्षात्कारार्थं सर्वाणि अनुशंसितानि कार्याणि कृष्णचेतनाय
सर्वदा कृष्णचिन्तनेव समाप्ताः भवन्ति। मानवजीवनस्य वास्तविक सिद्धिः सर्वदा कृष्णश्चेतनत्वे सर्वविधकार्यं कुर्वन् सर्वदा कृष्णस्य विषये जागरूकः भवितुं च निहितं भवति। प्रारम्भिकपदे कृष्णाय सर्वदा कार्यं कर्तुम् उपदिश्यते। कर्तव्यं वा नियोगं वा सर्वदा अन्वेष्टव्यं यतः सेकण्डमपि निष्क्रियं भवितुं दुष्टनीतिः। यदा तादृशः नियोगः वस्तुतः उन्नतः भवति तदा सः शारीरिकरूपेण कार्यं न करोति, परन्तु सः सर्वदा कृष्णस्य नित्यं चिन्तनेन अन्तः नियोजितः भवति। प्रारम्भे तु कृष्णसेवाया स्वेन्द्रियाणि नियोजितुं सर्वदा उपदिश्यते। कृष्णसेवाया विविधानि कार्याणि कर्तुं शक्यन्ते। अंतर्राष्ट्रीय कृष्ण चेतना संघस्य उद्देश्यः एतेषु कार्येषु आकाङ्क्षिणः भक्तानां निर्देशनार्थं साहाय्यं कर्तुं वर्तते। कृष्णचेतनायां कार्यं कुर्वत् आकृते कृष्णसेवाय केवलं दिवसे पर्याप्तघण्टाः न सन्ति। सदा क्रियाकलापाः नियोगादिवारात्रौ भवन्ति। येषः कृष्णचैतन्यस्य छात्रः आनन्देन करोति सः वास्तविक सुखस्य चरणाय कृष्णस्य कृते नित्यं संलग्नता कृष्णचेतनायाः विश्वे प्रसारणं च। भौतिकजगति सर्वदा कार्यं कुर्वन्नतीव श्रान्तः भवितुमर्हति, परन्तु कृष्णचेतनाया कार्यं करोति चेत् हरिकृष्णस्य जपं कृत्वा 24 घण्टाः भक्तिसेवाया प्रवृत्तः भवति, कदापि श्रान्तः न भवति। परन्तु यदि वयं किञ्चित् लौकिकं स्पन्दनं स्पन्दयामः तर्हि वयं शीघ्रमेव श्रमं प्राप्नुमः। आध्यात्मिकमञ्चे श्रान्तत्वस्य कोऽपि प्रश्नः नास्ति। आध्यात्मिकं मञ्चं निरपेक्षम् अस्ति। भौतिकजगति सर्वे इन्द्रियतृप्त्यर्थं कार्यं कुर्वन्ति। इन्द्रियाणां प्रयोज्यते श्रमस्य लाभाय, न तु वास्तविकः योगी तादृशं फलं कामयति। कृष्णादनाय कामाय तस्य नास्ति, कृष्णाय पूर्वमेव अस्ति। त्रयः कृष्णध्यानरूपेण युगे भारते भगवद्गीताया विहितं तीर्थानि यत्र योगिनः एकान्ते ध्यानं गच्छन्ति। परम्परागतरूपेण सार्वजनिकस्थाने योगः न कर्तुं शक्यते, परन्तु यथावत् कीर्तनमन्त्रयोगः अथवा हरे कृष्ण मन्त्रस्य जपस्य योगः हरे कृष्णाय कृष्ण कृष्णाय हरे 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 रामाय राम रामाय हरे हरे चिन्तितः अस्ति। यावन्तः जनाः उपस्थिताः सन्ति तावत् उत्तमम्। यदा भगवान् चैतन्यः महाप्रभुः भारते केचन 65 वर्षाणि पूर्वं कीर्तनं कुर्वन् आसीत् तदा सः प्रत्येकं समूहे षोडशजनानाम् आयोजनं कृत्वा जपस्य नेतृत्वं कृतवान्। तेषां सहस्राणि जनाः जपन्ति स्म। कीर्तने ईश्वरस्य नाम वैभवस्य सार्वजनिकजपे एषा सहभागिता अतीव सम्भवा। अस्मिन् युगे वस्तुतः सुलभा च अस्ति। यावद् योगस्य ध्यानप्रक्रिया तु तत् सुदुष्करम्। ध्यानयोगं कर्तुं विविक्तं तीर्थं च गन्तव्यमिति भगवद्गीताया विशेषेण उक्तम्। अनेषु शब्देषु गृहात् निर्गन्तुम् आवश्यकम्। अस्मिन् अतिजनसङ्ख्यायुगे विविक्तस्थानस्य अन्वेषणं सर्वदा न सम्भवति, परन्तु भक्तियोगे एतत् आवश्यकं नास्ति। भक्तियोगव्यवस्थायां नवम्बर भिन्नाः प्रक्रियाः सन्ति। श्रवणं, जपं, स्मरणं, सेवा, मन्दिरे देवस्य पूजा, प्रार्थना, आदेशं निर्वहणं, कृष्णस्य मित्रत्वेन सेवा, तस्य कृते यगच्छ। तेषु श्रवणं कीर्तनं श्रवणं जपं च महेत्तमं मन्यते। सार्वजनिक कीर्तने एकः व्यक्तिः हरे कृष्णं कृष्ण कृष्णं हरे रामं राम रामं हरे हरेति जपं कर्तुं शक्नोति। समूहे शृणोति, मन्त्रस्य अन्ते च समूहे प्रतिक्रिया कर्तुं शक्नोति, तथा च एवं श्रवणस्य प्रतिक्रिया भवति। एतत् स्वगृहे अल्पमित्रसमूहेन सह बहुभिः जनाभिः सह वा विशाले सार्वजनिकस्थाने सुलभतया कर्तुं शक्यते। बृहत्पुरे समाजे वा ध्यानयोगं कर्तुं प्रयत्नः करणीयः, परन्तु एषः स्वकीयः कल्पितः, न तु भगवद्गीताया अनुशंसितः विधिः इति अवगन्तुम्। योगव्यवस्थायाः सर्वा प्रक्रिया आत्मनः शुद्धिः एव। किञ्च एतत् शुद्धिः स्वस्य वास्तविकतादात्म्यस्य साक्षात्कारे शुद्धिः भवति।
शुद्धेऽहं शुद्धात्मा अहमयं विषयनास्मीति अवगन्तुम् अस्ति। भौतिक संपर्कात् वयं द्रव्येण सह तादात्म्यं कुर्मः, अहमिदं शरीरम् इति चिन्तयन्तः स्मः। परन्तु वास्तविकयुगं कर्तुं तस्य संवैधानिकस्थानं द्रव्यविशिष्टत्वेन अवगन्तुं भवति। विविक्तस्थानस्य अन्वेषणस्य ध्यानप्रक्रियायाः निष्पादनस्य च प्रयोजनम् अस्य अवगमनस्य आगमनम् एव। अयोग्यतया प्रक्रिया निष्पाद्यते चेत् एतत् अवगमनं न सम्भवति। सर्वथा चैतन्यं हा प्रभुविचारोऽयम्। अस्मिन् कल असहमतियुगे कलियुगे आध्यात्म साक्षात्कारस्य न उपायः नास्ति, इदमेव नामजपम्। नान्यथा विद्यते नान्यथा नान्यथा। सामान्यतया न्यूनातिन्यूनं पाश्चात्यजगद्योगव्यवस्थायां शून्यस्य ध्यानं भवति इति चिन्तितम्, किन्तु वैदिकसाहित्येषु कस्यापि शून्यस्य ध्यानं न अनुशंसितम्, अपि तु योगाय विष्णुध्यान इत्यर्थः इति वेदे भगवद्गीतायां अपि तत् पाल्यते। अनेकेषु योगसमाजेषु वयं पश्यामः यत् जनाः क्रॉसपदा अतीवऋजुः च उपविशन्ति, ततः ध्यानार्थं नेत्राणि निमीलन्ति, अतः तेषु 50% निद्रा गच्छन्ति। यतः यदा वयं नेत्राणि निमीलयामः चिन्तनार्थं विषयः नास्ति तदा वयं केवलं गच्छामः निद्रा कर्तुम्। अवश्यं भगवद्गीतायां श्रीकृष्णेन एतत् न अनुशंसितम्। अतीवऋजुः उपविष्टः नासिकाग्रं दृष्ट्वा अर्धनिमीलितं नेत्रम्। यदि निर्देशं न अनुसरति तर्हि परिणामः निद्रा भविष्यति नाधिकं किमपि। कदाचित् अवश्यं सुप्तस्य ध्यानं भवति, परन्तु योगनिष्पादनार्थं एषा प्रक्रिया न अनुशंसिता। एवं जागरणार्थं कृष्णः सदा नासिकाग्रं दृश्यमानं स्थापयति यदि उपदिष्टे, तत्रिक्तं सर्वदा अविक्षिप्तं भवितुमर्हति। यदि मनः व्याकुलं भवति वा यदि वा महत् कार्यं प्रचलति तर्हि एकाग्रता न प्राप्स्यति। ध्यानयोगे अपि भयहीनं भवितुमर्हति। आध्यात्मिक जीवने प्रवेशे भयस्य प्रश्नः नास्ति। ब्रह्मचारी च भवितुमर्हति सम्पूर्ण मैथुनविहीनः, न च एवं ध्यायमानस्य आग्रहः भवितुम् अर्हति। यदा आग्रहाः न सन्ति, एतां व्यवस्था सम्यक् निष्पाद्यते तदा सः मनः नियन्त्रयितुं शक्नोति। ध्यानस्य सर्वाणि आवश्यकतानि पूरयित्वा सर्वं विचारं कृष्णं विष्णुं वा स्थानान्तरितव्यम्, न तु स्वविचारं रिक्तस्थानं प्रति स्थानान्तरितव्यमिति। एवं ध्यानयोगव्यवस्थाया लीनामं चिन्तयन् सदा इति कृष्णे योगिनः स्पष्टतया आत्मा मनः शरीरम् आत्मा च शुद्ध्यर्थं महति कष्टं गन्तव्यं भवति। परन्तु एतत् तथ्यन्यत् अस्मिन् युगे केवलं हरे कृष्णस्य हरे कृष्णस्य 1999 इत्यस्य जपेनैव तत् सर्वाधिकं प्रभावी रूपेण कर्तुं शक्यते। कृष्ण कृष्ण हरे राम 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 हरे हरे। किमर्थमिदं? यतः एषः पारमार्थिकः शब्दस्पन्दनः कृष्णात् विभिन्नः अस्ति। यदा वयं भक्त्या तस्य नाम जपामः तदा कृष्णः अस्माभिः सह अस्ति। यदा च कृष्णः अस्माभिः सह अस्ति तदा अशुद्धत्वस्य का संभावना। फलतः कृष्ण चैतन्यमग्नाय कृष्ण नाम जपने तस्य सेवाया च सर्वदा योगस्य उच्चतम रूपस्य लाभं प्राप्नोति। लाभः अस्ति यत् तस्य ध्यान प्रक्रियायाः सर्वाणि कष्टानि न गृहीतव्यानि। तदेव कृष्ण चैतन्यस्य सौन्दर्यम्। योगे सर्वेषां इन्द्रियाणां नियन्त्रणम् आवश्यकम्। यदा सर्वेन्द्रियाणि नियन्त्रितानि भवन्ति तदा मनः विष्णुचिन्तने प्रवृत्तं भवितुमर्हति। एवं जीवनं जित्वा शान्तो भवति। मनो जितेति प्राप्यात्मा प्रागेव शान्तिं वाप्नोति। बीजी 6.7 अयं द्रव्यं जगत् महावनाग्निना उपमितः। यथा वने अग्निः स्वयमेव भवति, तथा अस्मिन् भौतिके यद्यपि वयं शान्तिपूर्वकं जीवितुं प्रयत्नशीलाः भवेम, तथापि महती ज्वाला सर्वदा भवति। न शक्यं शान्तिं जीवितुं कुत्रापि भौतिकलोके। यस्तु पारमार्थिकरूपेण स्थितस्य ध्यानयोगव्यवस्थायाः अनुभवात्मकदार्शनिकपद्धत्या वा भक्तियोगेन वा शान्तिः सम्भवति। सर्वे योगरूपाः पारमार्थिकजीवनार्थं भवन्ति,
परन्तु जप विधिस्मिन् योगे विशेषतया प्रभावी भवति। कीर्तना घण्टाभिः यावत् गच्छति श्रान्तः न भवति, परन्तु कतिपयनिमेषाभ्यधिकं सम्यक् निश्चलं पद्मस्थाने उपविष्टुं कठिनं। तथापि प्रक्रिया न कृत्वा भौतिकजीवनस्य अग्निः निष्प्रभः जातः केवलं अवैयक्तिक शून्यमिति नानुभवति, अपितु यथा कृष्णः अर्जुनाय कथयति परमं पदं प्रविशति। एवं प्रकारेण ध्यात्वा सदा देहमनः कर्माणि च नियन्त्रयन् मीमांसकः पारमार्थिकः भौतिकसत्त्वनिवृत्तिद्वारा ईश्वराज्यं प्राप्नोति इति। बीजी 6.15 कृष्णस्य धाम शून्यं नास्ति। प्रतिष्ठा इव प्रतिष्ठाने विविधाः नियोगाः सन्ति। सफलयोगी वस्तुतः ईश्वराज्यं प्राप्नोति यत्र आध्यात्मिक विविधता भवति। योग प्रक्रिया केवलं तस्मिन् निवासे प्रवेशार्थनात्मना उन्नयनस्य उपायाः एव सन्ति। वस्तुतः वयं तस्य धामस्य स्मः, परन्तु विस्मृताः सन्तः अस्मिन् भौतिके स्थापिताः स्मः। यथा उन्मत्तः भूत्वा उन्मत्ताश्रये स्थापितः भवति, तथा वयम् आध्यात्मिक परिचयस्य दृष्टिभ्रंशं कृत्वा उन्मत्ताः भूत्वा अस्मिन् भौतिकलोके स्थापिताः भवेमेवं भौतिकं जगत् एक प्रकारस्य उन्मत्तशरणं भवति। अत्र किमपि अत्यन्तं विवेकपूर्वकं न क्रियते इति वयं सुलभतया लक्षयितुं शक्नुमः। अस्माकं वास्तविकः व्यापारः बहिः गत्वा परमेश्वरस्य राज्ये प्रवेशः एव। भगवद्गीतायां कृष्णः स्य राज्यस्य सूचना ददाति, तथा च तस्य स्थितिः अस्माकं स्थितिः च सः किमस्ति किञ्च स्मः इति विषये निर्देशान् अपि ददाति। भगवद्गीतायां सर्वाणि सूचनानि निर्दिष्टानि सन्ति। तस्य ज्ञानस्य लाभं गृह्णीयात् सुबुद्धयः। चतुः शरीरमन नियन्त्रणरूपेण यो भगवद्गीतायां कृष्णः अर्जुनं नियुद्धाय चोद्यति स्म। यतः सः योद्धा आसीत्, युद्धं च तस्य कर्तव्यम् आसीत्। यद्यपि कृष्णः षष्ठे अध्याये ध्यानयोगव्यवस्था परिभाषयति, तथापि सः तस्याहुपरि बलं न ददाति। अर्जुनं वा स्वमार्गत्वेन अनुसरणं कर्तुं न प्रेरयति। कृष्णः स्वीकुर्वति यत् एषा ध्यानप्रक्रिया अतीव कठिना अस्ति। भगवः उवाच महाबाहो कुन्तीपुत्र चञ्चलचित्तस्य निरोधः सुदुष्करः न संशयः, किन्तु नित्याभ्यासेन वैराग्येण च सम्भवति इति। भा 6.35 अत्र कृष्णः मनसः नियन्त्रणस्य उपायत्वेन अभ्यासत्यागयोः बलं ददाति, किन्तु सः त्यागी काय? अतः अस्माकं किमपि त्यागः कदापि न सम्भवति, यतः वयं तादृशेषु विविधेषु इन्द्रियसुखेषु अभ्यस्ताः स्मः। अनियन्त्रितेन्द्रियभोगजीवनं यापयित्वा अपि वयं योगकक्षासु गच्छामः, सफलता प्राप्तुं च अपेक्षयामः। योगस्य सम्यक् निष्पादने तावन्तः नियमाः च सन्ति। अस्माकम् अधिकांशः धूम्रपान सदृशं सरलं आदतं कदापि त्यक्तुं न शक्नोति। ध्यानयोग व्यवस्था विषये स्वस्य प्रवचने कृष्णः घोषयति यत् अतिभोजनेन अल्पभोजनेन वा योगः सम्यक् कर्तुं न शक्यते। बुभुक्षितो न सम्यक् योगं कर्तुं न शक्नोति, न च अपेक्षिताधिकं खाद्य व्यक्तिं शक्नोति। भोजने प्रक्रिया मध्यमा भवेत्, केवलं शरीरं आत्मानं च एकत्र स्थापितुं पर्याप्तं जिह्वा भोगाय न भवेत्। यदा अस्माकं पुरतः स्वादिष्टानि व्यञ्जनानि आगच्छन्ति तदा वयं न केवलं एकं सज्जीकरणम् अपितु 2, 3, 4 च ऊर्ध्वं च ग्रहीतुम् अभ्यस्ताः भवेम। अस्माकं जिह्वा कदापि न तृप्ता भवति, परन्तु भारते न सामान्यन्यत् योगी प्रतिदिनं लघुचमचं तण्डुलं गृह्णाति, तस्मात् अधिकं किमपि न गृह्णाति। न च ध्यानयोगव्यवस्था निष्पादितुं शक्यते यदि अतिशयेन सुप्ते वा पर्याप्तं न निद्राति वा। न कृष्णः स्वप्ननिद्रा इति तादृशी कथयति। निद्रा गच्छामः अस्माकं स्वप्नः भविष्यति यद्यपि वयं तत् न स्मरामः। सुप्तस्य अतिशयेन स्वप्नयोगं सम्यक् कर्तुं न शक्नोति इति गीतायां कृष्णः सावधानः अस्ति। नित्यं 6 घण्टाभ्यधिकं न निद्रा कुर्यात्, न च अनिद्रा संक्रमितः रात्रौ निद्रा न शक्नुवन् योगं सफलतया कर्तुं शक्नोति। शरीरं हि सुस्थं स्थापनीयम्।
एवं कृष्णः शरीरस्य अनुशासनार्थने तावन्तः आवश्यकताः परिभाष्यति। एतानि सर्वाणि आवश्यकतानि तु मूलतः चतुर्णां मूलभूतनियमानां विभक्तुं शक्यन्ते। न वैधमैथुन सम्बन्धः, न मद्यपानं, न मांसभोजनं, न द्यूतम्। एते चत्वारः न्यूनतमाः नियमाः कस्यापि योगव्यवस्थायाः निष्पादनार्थम् अस्मिन् च युगे कः तानि कार्याणि निवर्तयितुं शक्नोति। योग निष्पादने अस्माकं सफलता निर्धारितुं तदनुसारं स्वस्य परीक्षणं कर्तव्यम्। अतीन्द्रिय सर्वदा परमात्मनि मनः समाहितं कर्तुं प्रयतेत। एकान्ते विविक्ते वसति मनः सदा सावधानतया नियन्त्रयेत्। निष्कामान् स्वामित्वभावान् च स्यादिति। बीजी 6.10। अस्मात् श्लोकात् वयं योगिना कर्तव्येति ज्ञातुं शक्नुमः यत् सः सर्वदा एकाकी स्थातुं शक्नोति। सभायां ध्यानयोगः कर्तुं न शक्यते। न्यूनातिन्यूनं भगवद्गीतानुसारं ध्यान व्यवस्थायां विविक्तस्थानं विहाय परमात्मने मनः समाहितं कर्तुं न शक्यते। भारते अद्यापि बहवः योगिनः कुम्भमेले समागच्छन्ति। सामान्यतया ते एकान्तस्थाने भवन्ति, परन्तु दुर्लभेषु अवसरेषु ते विशेषकार्यक्रमेषु भागं ग्रहीतुम् आगच्छन्ति। भारते अद्यापि सहस्राणि योगिनः ऋषयः च सन्ति। प्रत्येकं 12 वा ते विशेषेषु तीर्थस्थानेषु इलाहाबाद इत्यादिषु मिलन्ति। यथा अमेरिकादेशे तेषां व्यापारिणारुद्धे भवति योगी विविक्तवासातिरिक्तं कामविहीनं च योगं करोति काश्चन शक्तिसाध्येन मन्येत। न च जनेभ्यः दानं अनुग्रहेण वा स्वीकुर्यात्। यदि सः तस्य ध्यानयोगस्य सम्यक् निष्पादनं करोति तर्हि सः काननेषु, वनेषु, पर्वतेषु वा एकान्ते स्थित्वा समाजं सर्वथा परिहरति। यस्य कृते योगी जातः तस्य प्रत्ययः भवितव्यः सर्वदा। आत्मानं न मन्यते यतः सर्वदा परमात्मा परात्मा तस्य सह अस्ति। अस्मात् वयं पश्यामः यत् आधुनिकसभ्यतायां खलु अस्य ध्यानरूपस्य योगस्य सम्यक् निष्पादनम् अतीव कठिनम् अस्ति। अस्मिन् कालयुगे समकालीनसभ्यतायाः कारणात् वस्तुतः अस्माकम् एकान्तत्वं, निकामत्वं, निराक्षणत्वं च सम्भवं कृतम् अस्ति। ध्यानयोगस्य निष्पादनस्य विधिः कृष्णेन अर्जुनाय पर्याप्तविस्तारेण अग्रे व्याख्याता अस्ति। श्रीकृष्णाय कथ्यते योगाभ्यासार्थं विविक्तं गत्वा कुशतं भूमौ स्थापित्वा मृगचर्मेण मृदुवस्त्रेण च आच्छादयेत्। आसनन्न इति उच्चन्नातनी चञ्च तीर्थे स्थितम्। तत्र योगी सुदृढतया उपविश्य मनः इन्द्रियाणि च नियन्त्र्य हृदयशुद्धिं कृत्वा चित्तमेकबिन्दुनिधाय योगं कुर्यात्। बीजी 6 नवंबर 12। सामान्यतया योगिनः व्याघ्रचर्मणि वा मृगचर्मणि वा उपविशन्ति यतः सरीसृपाः तादृशचर्मणि तेषां ध्यानं बाधितुं न क्रन्दन्ति। ईश्वरस्य सृष्टौ सर्वस्य उपयोगाय अस्ति इति भाति। प्रत्येकस्य तरणौषधस्य च उपयोगाय भवति। किञ्चित् कार्यं च करोति यद्यपि वयं न जानीमः यत् तत् किम् अस्ति। अतः भगवद्गीतायां कृष्णेन किञ्चित् व्यवस्था कृता यत्र योगिनः सर्पचिन्ता न कुर्वन्ति। विविक्तवातावरणे उत्तमनासनं प्राप्य योगी आत्मा शरीरं, मनः, आत्मा च शुद्धीकर्तुम् आरभते। योगी न चिन्तयेत् अधुना अहं काश्चन अद्भुतशक्तयः साधिष्यामीति। कदाचित् योगिनः केचन सिद्धयः शक्तिः वा प्राप्नुवन्ति, किन्तु एते योगस्य प्रयोजनं न भवन्ति। वास्तविकयोगिनः तान् न प्रदर्शयन्ति। यथार्थयोगी मन्यते अहम् इदानीं द्रव्यवातावरणेन दूषितः अस्मि, अतः इदानीं मया आत्मनः शुद्धिः कर्तव्या इति। मनः शरीरं च नियन्त्रयितुं तावत् सुलभं कार्यं न भवति। भण्डारं गत्वा किमपि क्रेतुं शक्नुमः तावत् सुलभतया तान् नियन्त्रयितुं न शक्नुमः इति वयं शीघ्रमेव द्रष्टुं शक्नुमः। परन्तु कृष्णचेतनाया वयं यदा स्मः तदा तेषां नियमानाम् अनुसरणं सुलभतया कर्तुं शक्यते इति कृष्णः सूचयति। अवश्यं सर्वे यौनजीवनेन प्रेरिताः भवन्ति, परन्तु यौनजीवनं वस्तुतः निरुत्साहितं न भवति। अस्माकम् एतत् शरीरं यावत् अस्ति तावत् यौनकामना भविष्यति।
तथा च यावत् शरीरं वर्तेते तावत् तस्य परिपालनाय भोजनं कर्तव्यं, तस्य विश्रामं दातुं च निद्रा कर्तव्यम्। एतानि कार्याणि न कारयितुं न शक्नुमः, परन्तु वैदिकसाहित्येषु भोजन निद्रा संभोग आदिषु नियमनस्य मार्गदर्शिका अवश्यं ददति। यदि वयं सर्वथा योगव्यवस्थायाः सफलता अपेक्षया तर्हि अस्माकम् अनियन्त्रित इन्द्रियाणि अस्मान् मार्गेषु अधनेतुम् अनुमन्यन्ते। इन्द्रियविषयाणाम् अतः मार्गदर्शिकाः स्थापिताः भवन्ति। नियमेन मनः नियन्त्रयितुं शक्यते इति श्रीकृष्णः उपदेशं ददाति। यदि वयं कार्याणि न नियमयामः तर्हि अस्माकं मनः अधिकाधिकं व्याकुलं भविष्यति। न तु कर्माणि निवर्तनीयाः, अपि तु कृष्णचैतन्ये सदा निरतः मनसा निमित्ताः। कृष्णसम्बद्धे कस्मिंश्चित् कार्ये सदा निरतः इति वास्तविकः समाधिः। न तु समाधिस्थे निखाति न कार्यं करोति न निद्रा करोति न रमते कथंचन, अपि तु समाधिः कृष्णविचारे लीनः संयमितक्रियाः करणीयः इति परिभाषितुं शक्यते। अनिरुद्धचित्तस्य हि कृष्णः अग्रे वदति आत्मसाक्षात्कारः दुष्करं कार्यमिति। बीजी 6.36 अनिरुद्धस्य अश्वस्य आरोह्यस्य भयङ्करः इति कोऽपि जानाति। स कस्यापि वेगेन कस्यापि दिशि गन्तुं शक्नोति, तस्य सवारस्य किमपि हानिः भवितुं शक्नोति। यावत् मनः निरुद्धं भवति तावत् कृष्णः अर्जुनेन सह सहमतः यत् योगव्यवस्था खलु अतीव कठिनं कार्यम् अस्ति। किन्तु कृष्णः अपि वदति यस्य मनः सम्यक् उपायेन नियन्त्रितं प्रयत्ते च तस्य सफलतायाः श्वासनं भवति। समं न्यायः इति। भा 6.36 यत् साधनेन निहत्ते इति किम्? यथा उक्तं चतुर्णां मूलभूतनियामकसिद्धान्तानां अनुसरणं कृत्वा कृष्णचेतनाया लीनः स्वस्य कार्याणि निष्पादयितुं प्रयत्नः कर्तव्यः भवति। यदि कश्चित् गृहे योगं कर्तुम् इच्छति तर्हि तस्य अन्याः नियोगाः मध्यमाः इति निश्चयं कर्तव्यम्। स केवलं जीवनयापनार्थं दिवसस्य दीर्घघण्टाः परिश्रमं कर्तुं न शक्नोति। अत्यन्तं मध्यमं कार्यं कुर्यात्, अत्यन्तं मध्यमं भोजनं कुर्यात्, इन्द्रियाणि अत्यन्तं मध्यमतया तृप्य जीवनं शक्ति चिन्तारहितं रक्षेत्। एवं योगाभ्यासः सफलः भवेत्। योग्यसिद्धिप्राप्तिः किञ्चिदेन वक्तुं शक्नुमः। कृष्णः सूचयति यत् तस्य चैतन्यस्य सम्पूर्णतया वशं भवति चेत् योगे स्थितः भवति। योगाभ्यासेन मनः कर्मानुशासित्वा पारमार्थिकः सर्वकामविहीनः यदा योगः प्राप्तः इति उच्यते। बीजी 6.18 योगं प्राप्तस्य मनसः आदेशाश्रयः न भवति, अपि तु मनः तस्य वशं गच्छति। न च मनः निष्क्रान्तं निष्प्रभं वा कृष्णं विष्णुं वा सदा चिन्तनं योगिनः व्यापारः। योगी तस्य मनः बहिः गन्तुं न शक्नोति। एतत् अतीव कठिनं ध्वनितुं शक्नोति, परन्तु कृष्णचेतनाया सम्भवति। यदा कृष्णचैतन्ये सदा कृष्णसेवाया निरतः तदा कथं मनसः कृष्णाद् विभ्रमणं सम्भवति। कृष्णसेवाया मनः स्वयमेव नियन्त्रितम्। न च योगिना द्रवेन्द्रियतृप्तिकामना भवेत्। कृष्णचैतन्ये यदि तस्य कृष्णादनाय कामः नास्ति, निष्कामत्वं सम्भवति। इन्द्रियातृप्यकामं शुद्धिप्रक्रियाद्वारा अतिक्रान्तव्यं, किन्तु कृष्णकाम संवर्धनं कर्तव्यम्। केवलं अस्माभिः इच्छायाः स्थानान्तरणं कर्तव्यमिति एव। कामविधप्रश्नः न हि कामः नित्यसहचरः जीवस्य। कृष्णचैतन्येन येन स्वकामानां शुद्धिः भवति, इन्द्रियातृप्त्यर्थं एतावता वस्तूनि कामितुं स्थाने केवलं कृष्णसेवा एव वस्तूनि काम्यते। यथा वयं रुचिकरं भोजनं कामयामः, परन्तु स्वस्य कृते आहारपदार्थानि सज्जीकर्तुं स्थाने कृष्णाय तानि सज्जीकृत्य तस्मै अर्पयितुं शक्नुमः। न तु कर्मभिन्नमिति, किन्तु मम इन्द्रियाणां कृते अभिन्नचिन्तनात् कृष्णाय अभिन्नचिन्तनपर्यन्तं चैतन्यस्य स्थानान्तरणं भवति। वयं कृष्णाय सुन्दरं दुग्धं शाकं धान्यं फलं शाकाहारं च कृत्वा ततः तस्मै प्रार्थयन्तः ज्ञानस्य पिण्डः इन्द्रियाणि च मृत्युमार्गजालमिति प्रार्थयामः।
सर्वेषु इन्द्रियेषु जिह्वा परमभक्षिका दुर्निग्रहा च। इहलोके जिह्वा जिह्वा अति कठिनं भवति। अतः श्रीकृष्णेन अस्मान् जिह्वा विजयितं सुन्दरं प्रसादं आध्यात्मिकं भोजनं दत्तम्। अतः अस्य प्रसादस्य पूर्णतृप्तिम् आदाय तेषां भगवन्तं श्रीराधाकृष्णयोः महिमामण्डनं कुर्मः। प्रेम्णा चैतन्यस्य नित्यानन्द प्रभुयोः साहाय्यम् आह्वयामहेति। एवम् अस्माकं कर्म यजते यतः दैव वयं कृष्णाय अन्नं प्रयच्छति इति चिन्तयामः। अन्नस्य विषये अस्माकं व्यक्तिगता इच्छा न भवेयुः। कृष्णः तथापि दयालुः अस्ति यत् सः अस्मान् खादितुम् अन्नं ददाति। एवम् अस्माकम् इच्छा सिद्धा भवति। यदा कश्चित् स्वजीवनं एवं प्रकारेण ढालितवान् कृष्णस्य इच्छा तपोत्पन्न कृत्वा तदा योगे सिद्धिः प्राप्ता इति ज्ञेयं। केवलं गभीरं निःश्वासं कृत्वा केचन व्यायामाः करणं भागवतस्य विषये न योग्यः। चैतन्यस्य समग्र शुद्धिः आवश्यकी भवति। योग निष्पादने मनः न व्याकुलं भवेत् इति अतीव महत्वपूर्णम्। यथा निर्वायुस्थाने दीपः न भ्रमति तथा पारमार्थिकः नियतचित्तः सदा परमात्मध्याने स्थिरः तिष्ठति इति। बीजी 6.19 निर्वातस्थाने दीपकस्य ज्वाला ऋजुः तिष्ठति न च भ्रमति। मनः ज्वाला इव तावता द्रव्यकामाना प्रवहन् भवति यत् किञ्चित् क्षोभेन तच्चलति। मनसः किञ्चित् गतिः समग्रं चैतन्यं परिवर्तयितुं शक्नोति। अतः भारते गम्भीररूपेण योगं कुर्वन् परम्परागतः ब्रह्मचारी वा स्थितः। ब्रह्मचारी द्विविधः। एकः पूर्णब्रह्मचारी अपरः गृहस्थः ब्रह्मचारी इत्यर्थः। तस्य भार्या अस्ति, सः अनेन स्त्रिया सह निस्सङ्गं करोति, तस्य स्वपत्न्या सह सम्बन्धः कठोररूपेण नियमितः। एवं पूर्णब्रह्मचर्येण वा प्रतिबन्धित मैथुनेन वा मनः क्षोभं न भवति। तथापि यदा पूर्णब्रह्मचारी भवितुं व्रतं करोति तदा तस्य मनः यौनकामना व्याकुलं भवेत्। अतः भारते ये कठोर ब्रह्मचर्यव्रतेषु पारम्परिकयोगं कुर्वन्ति तेषां मातुः भगिन्या अपि एकान्ते उपविष्टुं न शक्यते। मनः तावत् चपलं यत् किञ्चित् सुझावः अपि विना सञ्चनितुं शक्नोति। योगी मनः एवं प्रशिक्षितं कुर्यात् यत् विष्णुध्यानात् ब्रह्मात्रयं पुनः कर्षति। एतदर्थं बहु अभ्यासस्य आवश्यकता वर्तते। तस्य वास्तविकं सुखं तस्य पारमार्थिक सुखानुभवे एव, न तु भौतिकेन्द्रियाणि इति ज्ञातव्यम्। इन्द्रियाणि न यजेतव्यानि, कामानि च न यजेतव्यानि, किन्तु आध्यात्मिकक्षेत्रे कामाः इन्द्रियातृप्तिः च द्वयमपि विद्यते। वास्तविकं सुखं भौतिकं कामुकं अनुभवं पारमार्थिकं भवति। अप्रत्ययश्चिदं ध्रुवं क्षोभं पति च। तेन विदितव्यं यत् सः यत् सुखं द्रव्येन्द्रियं प्राप्तुं प्रयत्ते तत् वस्तुतः सुखं न भवति। यथार्थतः योगिनः रमन्ते। कथं तु रमन्ते? रमन्ते योगिनो नन्ते तेषां भोगः सीमितः। सः सीमितः भोगः वास्तविकः सुखः। एतादृशः सुखः चाध्यात्मिकः, न तु भौतिकः इति। रामस्य वास्तविकः अर्थः यथा हरिराम इति। राम इत्यर्थः आध्यात्मिकजीवनद्वारा भोगः। आध्यात्मिकं जीवनं सर्वं सुखं, कृष्णं सर्वं सुखम्। अस्माभिः सुखस्य त्यागः न कर्तव्यः, परन्तु तस्य सम्यक् भोगः करणीयः। रोगग्रस्तः जीवनं भोक्तुं न शक्नोति, तस्य जीवनभोगः मिथ्याभोगः एव। यदा तु चिकित्सितः स्वस्थः च तदा भोक्तुं समर्थः भवति। तथा च यावत् वयं जीवनस्य भौतिकसङ्कल्पनायां स्मः तावत् वयं वास्तवतः न रमन्तः स्मः, अपि तु केवलं भौतिकप्रकृतौ अधिकाधिकम् उलझन्तः स्मः। यदि रोगी न खादितव्यः तर्हि तस्य अप्रतिबन्धित भोजनं वस्तुतः पन्हन्ति। तथा च यथा यथा वयं भोगं वर्धयामः तथा तथा जगति उलझन्तः भवेम। भौतिक जालात् मुक्तः अपि कठिनः भवति। योगस्य सर्वाणि व्यवस्थानि अस्मात् जालतः सशर्पन् आत्मानं विमोचितुं। भौतिक वस्तूनां मिथ्याभोगात् कृष्णचेतनायाः वास्तविक भोगं प्रति स्थानान्तरितुमुद्दिष्टाः सन्ति। श्रीकृष्णः कथयति समाधिनाखे सिद्धौ योगाभ्यासेन मनः सर्वथा निरुद्धं भवति। एतत् शुद्धचित्ततया आत्मनः दर्शनम्
आत्मनः आनन्दं च आनन्दं च लक्षणं भवति। तस्मिन् आनन्दे असीमे पारमार्थिक सुखे स्थितः पारमार्थिकेन्द्रियाणि रमते। एवं स्थापितः कदापि सत्यात् न गच्छति। एतत् प्राप्य महेतरं लाभं नास्ति इति मन्यते। तादृशे स्थितः सन् कदाचिदपि कष्टान्तरेऽपि न कम्पते। एतत् खलु द्रव्यसम्पर्कजन्यदुःखेभ्यः सर्वेभ्यः मुक्तिः इति। भा 20 जून 23, 2। एक अन्योग रूपं कठिनम् अक्रञ्च सुलभं स्यात्, परन्तु सर्वेषु सति कृष्णचेतना भोगप्रकल्पना पर्यन्तं स्वस्य अस्तित्वं शुद्धं कर्तव्यं, तदा सुखी भविष्यति। यदा सर्वान् कामान् परित्यज्य नैन्द्रियतृप्त्यर्थं करोति न च फलकर्मणि प्रवर्तते तदा योगमागत्यति कथ्यते। मनुष्येण स्वमनसा उन्नयनं कर्तव्यं न तु आत्मना हवन्त्यः। मनः सुहृदं सशर्तात्मनस्तस्य शत्रुस्तथा। बीजी 6.4 से 5। अस्माभिः स्वयमेव आध्यात्मिकस्तरं प्रति उन्नयनं कर्तव्यम्। अस्मिन् अर्थे स्वमित्रो स्वशत्रुः अवसरः अस्माकम् एव। चाणक्यपाण्डितस्य सुशोभनश्लोके न कश्चित् कस्यचित् मित्रं न कश्चित् शत्रुः। व्यवहारेणैव ज्ञायते कः मित्रं कः शत्रुः इति। न कश्चित् अस्माकं शत्रुः जायते न कश्चित् मित्रं जायते। एताः भूमिकाः परस्परव्यवहारे निर्धारिताः भवन्ति। यथा अस्माकं साधारणेषु अन्यस्य व्यवहारः भवति तथा एव व्यक्तिस्य स्वस्य व्यवहारः भवति। अहं स्वमित्रत्वेन वा शत्रुत्वेन वा कार्यं करोमि। मित्रत्वेन अहम् आत्मात्मत्वेन स्वस्थानं गन्तुं शक्नोमि तथा च कथञ्चित् वा अन्यथा भौतिकप्रकृतेः सम्पर्कं प्राप्तवान् इति दृष्ट्वा आत्मनः विच्छेदं कर्तुं यथा कार्यं कृत्वा भौतिकसंलग्नतायाः मुक्तिं प्राप्तुं प्रयतन्ते एवं सति अहं मम मित्रम्। किन्तु यदि एतत् अवसरं प्राप्य अपि अहं तत् न गृह्णामि तर्हि अहं स्वस्य दुष्टतमः शत्रुः इति मन्तव्यः। यस्य हि मनः जितो मनः सुहृतमः अकृतस्य तु तस्य मनः एव महेत् शत्रुः भविष्यति इति। भा 6.6 कथं स्वमित्रत्वं सम्भवति इति अत्र व्याख्यातम्। आत्मा इत्यस्य अर्थः मनः शरीरम् आत्मा इत्यर्थः। आत्मनः वदता यावत् देहगर्भे अस्मात् तावत् शरीरं निर्दिश्येत। तथापि यदा वयं शरीरसङ्कल्पम् अतिक्रम्य मानसिक मंचं प्रति उत्तिष्ठामः तदा आत्मा मनः निर्दिशति। किन्तु वस्तुतः यदा वयं यथार्थतया आध्यात्मिक मंचे स्थिताः भवेम तदा आत्मा आत्मानं निर्दिशति। वस्तुतः वयं शुद्धा आत्मानः स्मः। एवं स्वाध्यात्मविकासानुसारेण आत्मशब्दार्थः भिद्यते। यावत् निरुक्ते वैदिककोशे आत्मा शरीरं मनः आत्मा च इति निर्दिशति। तथापि भगवद्गीतायामस्मिन् श्लोके आत्मा मनः निर्दिशति। यदि योगद्वारा मनः प्रशिक्षितुं शक्यते तर्हि मनः अस्माकं मित्रम् अस्ति। परन्तु यदि मनः अप्रशिक्षितं त्यजते तर्हि सफलजीवनस्य संभावना नास्ति। यस्य आध्यात्मिकजीवनस्य विचारः नास्ति तस्य मनः एव शत्रुः। यदि कश्चित् केवलं शरीरम् इति मन्यते तर्हि तस्य मनः तस्य हिताय कार्यं न करिष्यति। केवलं स्थूलशरीरस्य सेवा कृत्वा जीवस्य अधिकां स्थितिं कृत्वा भौतिकप्रकृतौ फसितुं कार्यं करिष्यति। यदि तु शरीरात् विहाय आत्मात्मा इति स्थितिः ज्ञायते तर्हि मनः मुक्तिकारकं भवितुम् अर्हति। स्वयमेव मनसः किमपि कार्यं नास्ति, केवलं प्रशिक्षितुं प्रतीक्षते। संगतिद्वारा च सर्वोत्तमं कामः मनसः कार्यं तस्य संगत्यानुसारेण काम्यते। अतः यदि मनः मित्ररूपेण कार्यं कर्तुम् इच्छति तर्हि सत्संगतिः अवश्यं भवेत्। उत्तमः संगतिः साधुः अर्थात् कृष्णचेतना आध्यात्मिक साक्षात्कारः वा। क्षणिकवस्तूनाम् असत् यत् मनः सन्ति द्रव्यं शरीरं च क्षणिकम्। यदि केवलं शरीर सुखार्थं नियोजति तर्हि क्षणिकवस्तूनाम् अवस्थितः भवति। यदि तु आत्मसाक्षात्कारे प्रवर्तते तर्हि स किमपि स्थायि सत् इत्यत्र प्रवृत्तः भवति।
स्पष्टतया यदि कश्चित् बुद्धिमान् भवति तर्हि सहयोगस्य विविधरूपेषु एकेन आत्मसाक्षात्कारमञ्चे उन्नतिं कर्तुं प्रयत्नः सह संगतिं करिष्यति। परिणामः स्यात् यत् ये साधुः अवक्ताः वा तस्य द्रव्यसङ्गतिसङ्गं विच्छिन्दितुं शक्नुयुः। एषः सत्सङ्गतेः महत् लाभः। यथा कृष्णः अर्जुनाय भगवद्गीता वदति केवलम् अस्य स्नेहस्य सङ्गं छिन्दितुं। यतो हि अर्जुनः स्वकर्तव्यनिष्पादने बाधकविषयेषु आकृष्टः भवति, तस्मात् कृष्णः तानि वस्तूनि विच्छिन्दति। किमपि छिन्दितुं तीक्ष्ण नियन्त्रणावश्यकं भवति। मनः च तस्य आसक्तिः छिन्दितुं प्रायः तीक्ष्णवचनानि आवश्यकानि भवन्ति। साधुः चारः वा छात्रस्य मनः भौतिक आकर्षणात् विच्छिद्य तीक्ष्ण शब्दानां प्रयोगे दया न करोति। अविच्छिन्नतया सत्यं वदन् बन्धनं विच्छिन्दितुं समर्थः भवति। यथा भगवद्गीतायाः आरम्भे एव कृष्णः अर्जुनं प्रति तीक्ष्णतया वदति यत् यद्यपि सः विद्वान् इव वदति तथापि सः वस्तुतः प्रथमाङ्कस्य मूर्खः अस्ति। यदि वयं वस्तुतः अस्मात् भौतिकलोकात् विरक्तिम् इच्छामः तर्हि आध्यात्मिकगुरुतः तादृशं कठिनवचनं स्वीकुर्वन्तु सज्जाः भवेयुः। यत्र प्रबलशब्दानां आवश्यकता भवति तत्र समझौतायाः चाटुकारितायाः च कोऽपि प्रभावः नास्ति। भगवद्गीतायां तावत् देशेषु निन्दिता जीवनसङ्कल्पना। यस्मिन् देशे जातः तत् पूजनीयं मन्यते। या तीर्थं गत्वा तत्र साधुोपेक्षते स गदोपमा भवति। यथा शत्रुः सदैव हानिकर्तुं चिन्तयति तथा अप्रशिक्षितं मनः गभीरतरं भौतिकसंलग्नतायां कर्षयिष्यति। मनसा अनेन्द्रियाणि च अतीव कठिनं संघर्षं कुर्वन्ति शर्ताः। मनः अनेन्द्रियाणि निर्देशयति इति कारणतः मनः करणं परमं महत्त्वम्। मनोजितस्य परात्मा पूर्वमेव प्राप्यते शान्तिं वाप्तये। तादृशाय सुखदुःखं तापं शीतं मानं अनादरं च समानमिति। भ 6.7 मनसः प्रशिक्षणेन वस्तुतः शान्तिं प्राप्नोति। यतः मनः अस्मान् सर्वदा अनित्यवस्तूनि कर्षति। यथा अनिरुद्धः अश्वः विपदामार्गे रथं कर्षति। यद्यपि वयं स्थानित्यानि तथापि कथञ्चित् वा अनित्यवस्तूनाम् आकृष्टाः भवम्। परन्तु मनः केवलं कृष्णे एव निहितं चेत् सुलभतया प्रशिक्षितुं शक्यते। यथा दुर्गं महासेनापतेन रक्षणे सुरक्षितं भवति। यदि कृष्णं मनसः दुर्गं स्थापित्वा शत्रुप्रवेशस्य संभावना न भविष्यति। भौतिक शिक्षा, धनं, शक्तिः च मनसः नियन्त्रणे न साहाय्यं करिष्यन्ति। प्रार्थयति महाभक्तः कदात्वा सत्यं चिन्तयितुं शक्ष्यामि। मम मनः सर्वदा कर्षति, परन्तु कृष्णपादकमले मनः समाधातुं समर्थमात्रेण स्पष्टं भवति इति। यदा मनः स्पष्टं भवति तदा परमात्मनः ध्यानं सम्भवति। परमात्मा वा परात्मा व्यक्तिना सह हृदयान्तर्गतः सदा। योगव्यवस्थायां मनः एकाग्रं कृत्वा हृदयस्य अन्तः उपविष्टस्य परमात्मस्य उपरि केन्द्रीकरणं भवति। भगवद्गीतातः पूर्वोद्धृतश्लोकेन ज्ञायते यत् यः मनः जित्वा अनित्यवस्तूनां सर्वसङ्गम् अतिक्रान्तवान् सः परमात्मविचारे लीनः भवितुम् अर्हति इति। तथा लीनः सर्वद्वन्द्वमिथ्यासनज्ञा विवर्जितः भवति। पञ्चन्योगे द्वैतस्य तथा पदनामस्य मुक्तिरूपेण अयं भौतिकः संसारः द्वैतस्य जगत् अस्ति। एकस्मिन् क्षणे वयं ग्रीष्मकालस्य तापस्य अधीनाः भवेम, परस्मिन् क्षणे च शिशिरस्य शीतस्य अधीनाः भवेम। अथवा एकस्मिन् क्षणे वयं सुखिनः परस्मिन् क्षणे दुःखिताः च स्मः। एकस्मिन् क्षणे सम्मानितः परस्मिन् क्षणे अपमानितः। द्वन्द्वजगति विपर्यं विज्ञाय एकैकं वस्तु अवगन्तुं न शक्यते। मानः किमिति ज्ञातुं न शक्यते यावत् अहम् अनादरं न अवगच्छामि। तथा च दुःखं किमिति न अवगन्तुं न शक्नोमि यदि मया कदापि सुखं नास्वादितं। न च सुखं किमिति अवगन्तुं शक्नोमि यावत् मया दुःखं नास्वादितं। तादृशद्वन्द्वान् अतिक्रान्तव्याः। परन्तु यावत् एतत् शरीरमत्र अस्ति तावत् एतानि द्वन्द्वानि अत्र अपि भविष्यन्ति।
यावत् शारीरिक संकल्पना बहिः गन्तुं प्रयत्तेन दुर्शरीरात् बहिः पितुर्शारीरिक संकल्पनात् बहिः तावत् पर्यन्तं तादृशद्वन्द्वान् सहितुं शिक्षितव्यं। भगवद्गीताया द्वितीयाध्याये कृष्णः अर्जुनं ज्ञापयति यत् दुःखसुख्यो द्वन्द्वं शरीरमात्रेण भवति। यथा त्वक्रोगे त्वक्कण्डुः वा कण्डूयमानत्वात् तदनन्तरं तत्खर्चयितुं न उन्मत्तः भवेत्। मशकाः दंशन्ति इति कारणेन एव अस्माभिः उन्मत्तः न कर्तव्यः न त्यक्तव्यः। एतावन्तः द्वन्द्वाः सहनीयाः सन्ति, परन्तु यदि मनः कृष्णचेतनाया निहितं भवति तर्हि ते सर्वे द्वन्द्वाः तुच्छाः इव भासन्ते। कथं तादृशं द्वन्द्वं सहते? आत्मसाक्षात्कारे प्रतिष्ठितः उच्यते। प्राप्त ज्ञान साक्षात्कारेण पूर्णतृप्तः सन् योगी मीमांसकः वा उच्यते। तादृशः पारमार्थिकः सन्नितः च स सर्वं शिलाखण्डं पाषाणं वा सुवर्णं वा समानं पश्यति इति। बीजी 6.8 ज्ञानस्य अर्थः सैद्धान्तिकं ज्ञानं विज्ञानं च व्यावहारिकं ज्ञानं निर्दिशति। यथा विज्ञानस्य छात्रस्य सैद्धान्तिक वैज्ञानिक संकल्पना अपि च अनुप्रयुक्तविज्ञानस्य अध्ययनं कर्तव्यं भवति। केवलं सैद्धान्तिकज्ञानेन सहायता न भविष्यति। एतद् ज्ञानमपि प्रयोक्तुं शक्नुवन्तं भवितुमर्हति। तथा योगे न केवलं सैद्धान्तिकं ज्ञानम् अपि तु व्यावहारिकं ज्ञानं भवेत्। केवलं नेहमिदं शरीरम् इति अवगत्य तत्सह कालं व्यर्थरूपेण कार्यं करणं न साहाय्यं करिष्यति। एतावन्तः समाजाः सन्ति यत्र सदस्याः धूम्रपानं पेयं च कुर्वन्तः कामुकजीवनं च आनन्दयन्तः वेदान्तदर्शनस्य गम्भीरतापूर्वकं चर्चा कुर्वन्ति। यदि केवलं सैद्धान्तिकरूपेण ज्ञानं भवति तर्हि तस्य लाभः न भविष्यति। एतत् ज्ञानं अवश्यं प्रदर्शयितव्यम्। यः अहमिदं शरीरम् इति यथार्थतया अवगच्छति स वास्तवतः स्वस्य शरीरस्य आवश्यकता न्यूनीकरोति। न अहमिदं शरीरम् इति चिन्तयन् शरीरस्य आग्रहान् वर्धयति तदा तत् ज्ञानं के प्रयोजनं? पार्श्वतः ज्ञानं विज्ञानं च भवति चेत् एव मनुष्यः तृप्तः भवितुम् अर्हति। यदा कश्चन व्यक्तिः आध्यात्मिक साक्षात्कारस्य व्यावहारिकस्तरस्य स्थितः भवति तदा स वस्तुतः योगे स्थितः इति ज्ञेयम्। न तु योगकक्षासु निरन्तरं गच्छेत् तथापि जीवनपर्यन्तं तत् एव तिष्ठेत्। व्यावहारिक साक्षात्कारः भवितुमर्हति। तस्य च व्यावहारिक साक्षात्कारस्य किं लक्षणम्? मनः शान्तं न पुनः भौतिकलोकक्षणेन व्याकुलं भविष्यति। एवं संयमितः भौतिकस्फुरणा न आकृष्टः सर्वं च शिलाः सुवर्णं वा समानं पश्यति। भौतिक सभ्यतायां केवलम् इन्द्रियाणां तृप्त्यर्थं एतावता सामग्री उत्पाद्यते। एतानि वस्तूनि भौतिक उन्नतिध्वजस्य अधः उत्पाद्यन्ते। योगे स्थितः वीथिकायां तावदेव कचरान् इव पश्यति। भूयस् पुरुषः सर्वान् प्रामाणिकान् शुभकामनान् मित्रशत्रून् ईर्ष्यान् पुण्यान् पापान् उदासीनान् निष्पक्षान् च समानचित्तेन अवलोकयति चेत् अद्यापि अधिकान् उन्नतः इति उच्यते इति। बीजी 6.9 मित्राणि भिन्नानि सन्ति। अस्ति सुहृतः स्वभावतः शुभकामना सदा कल्याणकामो। मित्रं साधारण मित्रं निर्दिष्टि उदासीना च तटस्थः। अस्मिन् द्रव्ये कश्चित् मम शुभकामनी मित्रं वा न मित्रं न शत्रुः किन्तु तटस्थः। मम शत्रुणा च मध्यस्थं कश्चिद् न कार्यं कुर्यात्। अस्मिन् श्लोके सः मध्यस्थः इति उच्यते। कञ्चित् पुण्यं पापं च स्वगणनानुसारेण पश्येत्। यदा तु सः पारमार्थिकः स्थितः भवति तदा एते सर्वे मित्राणि शत्रवः वा यत् किमपि निवर्तन्ते। यदा तत्त्वतः विद्वान् भवति तदा न कञ्चित् शत्रुमित्रं वा न पश्यति। यतो हि वस्तुतः न कश्चित् मम शत्रुः न कश्चित् मम मित्रं न कश्चित् मम पिता न कश्चित् मम माता इत्यादि। वयं सर्वे केवलं पितृमातृसन्ततिमित्रशत्रुपापि सन्तादिवशेन मञ्चे क्रीडन्तः जीवाः स्मः। तावन्तः पात्राणि स्वभागं निर्वहन्ति इति महत् नाटकमिव अस्ति।
तथापि मंचे कश्चन व्यक्तिं शत्रुर्वायेत् किमपि भवेत्, परन्तु मंचात् बहिः सर्वे अभिनेतारः मित्राणि सन्ति। तथा चैत्यः शरीरस्य वयं भौतिकप्रकृतेः मंचे क्रीडामः एतावता पदानि च परस्परं संलग्नाः स्मः। अहं चिन्तयन् अस्मि यत् एषः मम पुत्रः अस्ति, परन्तु वस्तुतः अहं पुत्रं जनितुं न शक्नोमि। न सम्भवति। परमं केवलं शरीरं जनितुं शक्नोमि। न हि कस्यचित् पुरुषस्य सामर्थ्ये जीवजननं। मैथुनमात्रेण न प्रजायते जीवः। श्रावसि पायसि कृणे जीवं स्थापनीयम् इति श्रीमद्भागवत निर्णयः। एवं शरीरयोः बहुविधाः सर्वे सम्बन्धाः तावत् एव मञ्चक्रीडा एव। यथार्थतः साक्षात्कृतः युगे प्राप्तः न पुनः तान् शरीरभेदान् पश्यति। षष्ठन् अस्फल्ययोगिना दैवं न तु भगवद्गीता ध्यानयोगप्रक्रिया तिरस्कुर्वति सच्चिदानन्दविधिं परिचिनोति, परन्तु अस्मिन् युगे न सम्भवति इति अपि सूचयति। एवं भगवद्गीतायाः षष्ठाध्याये विषयः श्रीकृष्णार्जुनेन शीघ्रं निपात्यते। अर्जुनः अनन्तरं पृच्छति, यस्य श्रद्धा पुरुषस्य का गति, यः न धीर्ति, यः आदौ आत्मसाक्षात्कार प्रक्रियां गृह्णाति, पश्चात् लौकिकबुद्ध्या निवर्तते, एवं मीमांसायां सिद्धिं प्राप्नोति। बीजी 6.37। अनेषु शब्देषु अस्फल्ययोगिना के भवति इति पृच्छति। यः योगं कर्तुं प्रयते किन्तु कथञ्चित् निवर्ते न सिद्ध्यति। इदं किमप्यथा छात्रः विद्यालयं त्यक्त्वा उपाधिं प्राप्नोति। अन्यत्र गीतायां श्रीकृष्णः अर्जुनं दर्शयति यत् बहुषु पुरुषेषु अल्पाः एव सिद्ध्यर्थं प्रयतन्ते ये च अल्पाः एव सफलाः भवन्ति इति। अतः अर्जुनः विशालसंख्यायाः स्फलतायाः अनन्तरं जिज्ञास्ति। पुरुषस्य श्रद्धायुगव्यवस्थायाः सिद्ध्यर्थं प्रयते चैप्यर्जुनः दर्शयति यत् सः लौकिकचित्ततायाः कारणेन एतां सिद्धिं प्राप्नुयात्। हे महाबाहो, कृष्णार्जुनः अग्रे वदति, एतादृशः पुरुषः पारमार्थिकः मार्गाद् व्यभिचारितः सन् न विदीर्णमेघ्यव नश्यति, कस्मिन् अपि मण्डले स्थितः नास्ति। बीजी 6.38। मेघैर् यदा वायुना विदीर्णः भवति तदा सः पुनः एकत्र पुनः संशोध्यति। एतत् मे संशयः कृष्ण, तत्सर्वं प्रहरणं प्रार्थयामि। आत्मना तु न कश्चित् लभ्यते यः तस्य संशयस्य नाशनं कर्तुं शक्नोति इति। बीजी 6.39। अर्जुनः एतत् प्रश्नं पृच्छति अस्फल्ययोगिना यथा भविष्यजनाः निरुत्साहिताः न भवेयुः। योगिना अर्जुनः हठयोगं ज्ञानयोगं भक्तियोगं च निर्दिशति, न तु ध्यानमेव योगरूपमिति। ध्याता दार्शनिकः भक्तश्च सर्वे योगिनः मन्तव्याः। ये सफलाः पारमार्थिकाः भवितुं प्रयतन्ते तेषां सर्वेषां कृते अर्जुनः प्रश्नं कुर्वन् अस्ति। कथञ्चित् तस्मै श्रीकृष्णः प्रत्युत्तरति। अत्र गीतायाम् अनेषु बह्वीषु स्थानेषु एव श्रीकृष्णः भगवन् इति निर्दिश्यते। अयं भगवतः सङ्ख्यातनामान्तरम्। भगवान् कृष्णस्य षट् ऐश्वर्यस्य स्वामी इति सूच्यते। सः सर्वशोभा, सर्वधनं, सर्वशक्ति, सर्वैश्वर्यं, सर्वं ज्ञानं, सर्वत्यागं च धारयति। एतेषु ऐश्वर्येषु जीवाः परमितरूपेण भागं गृह्णन्ति। कुले, नगरे, देशे, गृहे वा प्रसिद्धः स्यात्, परन्तु न कश्चित् श्रेष्ठो प्रसिद्धः यथा श्रीकृष्णः। जगतः नेतारः कतिपयवर्षेभ्यः एव प्रसिद्धाः भवेयुः, परन्तु भगवान् श्रीकृष्णः 5,000 वर्षपूर्वं प्रादुर्भूतः अद्यापि पूजितः अस्ति। अतः पूर्णतया षट् ऐश्वर्यान्यस्य सः ईश्वरः स्मर्यते। भगवद्गीतायां कृष्णः अर्जुनं परमेश्वरं वदति, तथा च तस्य सम्पूर्णं ज्ञानं ज्ञेयम्। भगवद्गीता कृष्णेन सूर्याय अर्जुनाय च प्रदत्ता, परन्तु भगवद्गीता कृष्णाय प्रदत्ता इति कुत्रापि न उक्तम्। किमर्थम्? सम्पूर्णं ज्ञानं ज्ञेयं सर्वं जानाति इत्यर्थः। एतत् ईश्वरमात्रस्य विशेषणम्। कृष्णः सर्वं जानाति इति कारणतः अर्जुनः असिद्धयोगिनः दैवं प्रति एतत् प्रश्नं तस्मै स्थापयति। अर्जुनस्य सत्यानुसन्धानस्य सम्भावना नास्ति।
तस्य केवलं सम्पूर्ण स्रोतः सत्यं प्राप्तव्यं भवति। एषा च शिष्योत्तरव्यवस्था। कृष्णाय पूर्णाय कृष्णात् प्राप्तं ज्ञानमपि पूर्णम्। यदि अर्जुनः एतत् सम्पूर्णं ज्ञानं प्राप्नोति तथा वयम् अर्जुनात् यथा उक्तं तथा प्राप्नुमः तर्हि वयं सम्पूर्णं ज्ञानमपि प्राप्नुमः। किञ्च एतत् ज्ञानं भगवानुवाच पृथा पुत्रः शुभकर्मणि निरतः पारमार्थिकः लोके वा आध्यात्मिक लोके वा विनाशं न मिलति। शुभं करोति सखी न दुष्टाभिभूतः कदाचन इति। बीजी 6.40। अत्र कृष्णः सूचयति यत् योगसिद्धेः प्रयत्नः अत्यन्तं शुभः प्रयासः अस्ति। एवं शुभं किमपि प्रयत्नेन न अवनतिः कदाचन। वस्तुतः अर्जुनः अतीवोपयुक्तं बुद्धिमान् च प्रश्नं पृच्छति। भक्तिमञ्चात् पत्नं न असामान्यं। कदाचित् नवयुवकः भक्तः नियमविधानं न पालयति। कदाचित् मद्यपानं करोति वा किञ्चित् स्त्रीकर्षणेन फसति। एते योगसिद्धिमार्गे बाधकाः सन्ति। श्रीकृष्णः तु चौदनात्मकम् उत्तरं ददाति यतः सः अर्जुनाय कथयति यत् यदि निष्कपटतया केवलं एकप्रतिष्ठं मूल्यम् आध्यात्मिकं ज्ञानं संवर्धयति चेत् सः कदापि भौतिकभ्रमं न पत्यति इति। तत् तस्य प्रयत्नस्य निष्कपटतायाः कारणात्। वयं दुर्बलाः, भौतिकशक्तिः च अतिबलवती इति सर्वदा ज्ञेयम्। आध्यात्मिक जीवनं स्वीकुर्वन् न्यूनाधिकं भौतिकशक्तिविरुद्धं युद्धं घोषितुं भवति। भौतिकशक्तिः यथाशक्ति सशर्तं आत्मानं फसितुं प्रयते। यदा च सशर्तात्मा ज्ञानस्य आध्यात्मिक उन्नतिं कृत्वा स्वल्पन्तौ बहिः गन्तुं प्रयते तदा भौतिकस्वभावः आकाङ्क्षिणी आध्यात्मिकायाः कियत् परीक्षणार्थं तस्याः प्रयत्नेषु अधिकं कठोरः प्रबलः च भवति निष्कपटः अस्ति। ध्रुवशक्तिः माया वा तदा अधिकानि लोभानि प्रदास्यति। अस्मिन् विषये विश्वामित्रमुनेः महाराजस्य क्षत्रियस्य कथा अस्ति। यः स्वराज्यं त्यक्त्वा अधिकाधिकम् आध्यात्मिकान् उन्नतिं प्राप्तुं योगप्रक्रियाम् अङ्गीकृतवान्। तस्मिन् समये ध्यानयोगप्रक्रियायाः निष्पादनं सम्भवम् आसीत्। विश्वामित्रमुनिः तावत् ध्यानं कृत्वा स्वर्गराज्येन्द्रः तं दृष्ट्वा चिन्तयति यत् एषः पुरुषः मम पदं धारयितुं प्रयते इति। स्वर्गग्रहाः अपि भौतिकाः सन्ति। स्पर्धा च अस्ति। कोऽपि व्यापारी अन्यव्यापारी तं अतिक्रमितुं न इच्छति। विश्वामित्रमुनिः वास्तवमेव निष्कासयिष्यति इति भयात् इन्द्रः मेनकां स्वर्गसमाज कन्यायाः यौनप्रलोभनाय प्रेषितवान्। मेनका स्वाभाविकतया सुशोभना मुनिध्यानविघ्नार्थम्। ननु तस्याः कङ्कणाध्वनिं श्रुत्वा तस्याः स्त्रीत्वं ज्ञात्वा सदैव ध्यानात् उपरि दृष्ट्वा तादृष्ट्वा तस्याः सौन्दर्येण मोहितः अभवत्। फलतः तयोः संयोगेन सुन्दरी शकुन्तला जाता। शकुन्तला जाते विश्वामित्रः शोचति स्म त्याजहो अहं केवलं आध्यात्मिकं ज्ञानं संवर्धयितुं प्रयतमानोऽस्मि पुनः फसितवान् इति। पलायनमुद्यमानं मेनकापुत्री सुन्दरी पुरतः न दण्डयामास। याचनापि विश्वामित्रस्तथापि गन्तुं सङ्कल्पम् अकरोत्। एवं योगमार्गे असफलतया सर्वा सम्भावना वर्तते। विश्वामित्रमुनिसदृशो महामुनिः अपि द्रव्यमोहात्पत्ति। यद्यपि मुनिः तावत् कालं यावत् पतितः तथापि सः पुनः योगप्रक्रियायाः सह गन्तुं सङ्कल्पं कृतवान्। अस्माकं सङ्कल्पः एषः एव भवेत्। कृष्णः अस्मान् सूचयति यत् एतादृशा असफलताः निराशायाः कारणं न भवेयुः। तत्र असफलता सफलतायाः स्तम्भः इति प्रसिद्धं सुभाषितम्। विशेषतः आध्यात्मिकजीवने असफलता निरुत्साहजनकं न भवति। श्रीकृष्णः अतीव स्पष्टतया वदति यत् असफलता अस्ति चेदपि लोके वा पुरे वा हानिः नास्ति। अध्यात्मसंस्कृतेः शुभरेखा याति यः कदाचन सर्वथा न जयते। अधुना फलस्य अध्यात्मस्य वस्तुतः ते भवति। श्रीकृष्णः विशेषतया व्याख्यायते। असफलः योगी पूर्णग्रहेषु बहूना वर्षाणां भोगं कृत्वा सज्जनकुले धनिककुलीन कुटुम्बे वा जायते अथवा पारमार्थिककुले जन्मं गृह्णाति ध्रुवं प्रज्ञां हान्। ननु लोके तादृशं जन्म दुर्लभमिति। भ
6.41 से 42। ब्रह्मांडे बहवः ग्रहाः सन्ति, उच्चेषु ग्रहेषु अधिकानि आरामाः सन्ति, आयु दीर्घः भवति, निवासिनः अधिकं धार्मिकाः ईश्वर्याः च सन्ति। पृथिव्याः षट् मासानाः उच्चग्रहेषु एकदिनतुल्यत्वात् अस्फलः योगी यत्तेषु उच्चेषु ग्रहेषु बाहुना बहुषु वर्षेषु तिष्ठति। वैदिक साहित्येषु तेषां आयुः 10 वर्षसहस्राणि इति वर्णितम् अस्ति। अतः एकः अस्फलः अपि सः तेषु उच्चेषु ग्रहेषु पदोन्नतः भवति। तत्र तु नित्यं स्थातुं न शक्यते। यदा पुण्यस्य फलं वा परिणामं वा समाप्तं भवति तदा तस्य पृथिव्याः पुनरागमनं भवति। तथापि प्रत्यागत्य अप्यस्फलयोगी सौभाग्य सह मिलति, यतः सः अतीव समृद्धे कुटुम्बे पुण्य वा जन्म लभते। सामान्यतः कर्मनियमानुसारं यदि पुण्यकर्माणि प्रवर्तयति तर्हि परजन्मनि जन्म अतिकुलीन कुटुम्बे वा अतिधनवन्त कुटुम्बे वा महाविद्वान् भवति, अतिसुन्दरी वा जायते। सर्वथापि ये आध्यात्मिक जीवनं निश्चलत्यारभन्ते तेषां परजन्मनि मानवजन्मस्य गारण्टी भवति। न केवलं मानवजन्म अपितु अत्यन्तं पुण्यवान् अथवा अतीव धनिक परिवारे जन्म। एवं सुजन्मना तस्य भाग्यं पूर्वपुण्यकर्मणा ईश्वरप्रसादात् च विज्ञेयम्। एतानि सुविधानि भगवता दत्तानि सन्ति, ये अस्मान् तस्य प्राप्तेः साधनानि दातुम् इच्छति। कृष्णाय केवलं द्रष्टुम् इच्छति यत् वयं निष्कपटाः स्मः। श्रीमद्भागवते उपन्यत् प्रत्येकस्य व्यक्तिविशेषस्य जीवने स्वकीयं कर्तव्यं भवति, स्थितिं न कृत्वा समाजं च न कृत्वा। यदि तु विहितं कर्तव्यं त्यक्त्वा कथञ्चित् भावात् वा संसर्गात् वा उन्मादात् वा यत्किमपि कृष्णस्य आश्रयं लभते, यदि च अपरिपक्वतायाः कारणात् भक्तिमार्गात् पते, तथापि तस्य हानिः नास्ति। तस्य अपरिपक्वे यदि कश्चित् स्वकर्तव्यं सम्यक् निष्पादयति परन्तु ईश्वरस्य समीपं न गच्छति तर्हि सः अर्जयति, तस्य जीवनं खलु लाभहीनम् अस्ति। युग्मञ्चात् पत्ति चैपि कृष्णाभ्युपक्तः श्रेष्ठः। कृष्ण अपि सूचयति यत् सर्वेषां सत्कुटुम्बानां मध्ये सफलवणिजानां वा दार्शनिकानां वा ध्यानिनां वा कुटुम्बानां मध्ये सर्वोत्तमः योगिनां कुटुम्बः एव अतिधनवत् कुटुम्बे प्रसूतिः भ्रान्तो भवेत्। महती धनं दत्तस्य पुरुषस्य तानि धनं भोक्तुं प्रयत्नः सामान्यः। एवं धनिनाः पुत्राः प्रायमत्ताः वेश्यालुब्धाः वा भवन्ति। तथा च पुण्यकुटुम्बे ब्राह्मणकुटुम्बे वा जन्म प्राप्य प्रायः अतीव प्रफुल्लितः गर्वितः भवति। अहं ब्राह्मणाय अहं पुण्यवान् इति। धनिक पुण्यकुटुम्बयोः अवनति संभावना भवति, परन्तु योगी गणे भक्तकुटुम्बे वा जन्म प्राप्य तस्य आध्यात्मिक जीवनस्य पुनः संवर्धनस्य संभावना बहु अधिका भवति। यस्मात् सः पतितः कृष्णः अर्जुनाय कथयति, एतादृशं जन्म गृहीत्वा पुनः पूर्वजन्मस्य दिव्यं चैतन्यं पुनरुत्थाप्यते, पूर्णसिद्ध्यर्थं च कुरु पुत्र, अग्रे प्रत्युः कर्तुं प्रयते इति। भा 6.43-2 योगकर्तृ कुले जातः सन् पूर्वजन्मनि कृतानि आध्यात्मिक कर्माणि स्मर्यन्ते। यः कश्चित् कृष्णचेतना गम्भीरतापूर्वकं गृह्णाति सः सामान्यः व्यक्तिः नास्ति, सः पूर्वजन्मनि अपि तथैव प्रक्रिया कृतवान् स्यात्। किमर्थमिदं? पूर्वजन्मस्य दिव्यचैतन्यबलेन स्वयमेव योगसिद्धान्तेषु आकृष्टः भवति। अन्विष्य अपि बीजी 6.44 भौतिकजगत्यस्माकं सम्पत्ति जीवनात् अन्यतमं न वहति इति अनुभवः अस्ति। मम बैंके कोटिरूप्यकाणि सन्ति स्यात्, परन्तु मम शरीरस्य समाप्तिमात्रेण मम बैंक शेषः अपि भवति। मृत्योः समये बैंक शेषः मया से न गच्छति, अनेन भोक्तृतट्टे एव तिष्ठति। आध्यात्मिक संस्कृतौ तत् न भवति। आध्यात्मिक मंचे अत्यल्पं परिमाणं प्रवर्तयति चेत् सः तत्स्मिन् समग्रं जीवने नयति, ततः पुनः उद्धरति च यदा एतत् ज्ञानं व्यत्यस्तं उद्धरति ज्ञातव्यन्यतिदानीं तुला समापनं कृत्वा योगं सम्पन्नं कर्तव्यम्। अन्यजन्मनि प्रक्रिया समाप्तुं न गृह्णीयात्, किन्तु अस्मिन् जन्मनि समाप्तुं सङ्कल्पं कुर्यात्।
अस्माभिः निश्चयकरणे यत् अन्तिम जीवने कथञ्चित् वा मया आध्यात्मिक संवर्धनं न समाप्तम्। इदानीं कृष्णेन अनावसरः दत्तः अस्मिन् जीवने तत् समापनं करोमीति। एवं शरीरं त्यक्त्वा न पुनस्तत्र जन्मजरारोगं मृत्युः सर्वत्र न जनिष्यति, अपि तु कृष्णं प्रति आगमिष्यति। कृष्णपादकमलेषु शरणं गृह्णाति लोकमिदं केवलं विपत्तिस्थानं पश्यति। आध्यात्मिक संस्कृतेः कृते भौतिकः संसारः वस्तुतः योग्यः एव। श्री भक्ति सिद्धांत सरस्वती वदति स्म, इदं स्थानं न सज्जनयोग्यमिति। कृष्णस्य समीपं गत्वा आध्यात्मिक प्रत्यः प्रयासं कृत्वा हृदयस्य अन्तः स्थितः कृष्णः दिशा दातुमारभते। गीतायां श्रीकृष्णः कथयति यत् स्मर्तुमिच्छन्तस्य स्मरणं ददाति, विस्मर्तुमिच्छन्तस्य विस्मरणम् अनुमन्यते इति। सब कृष्णेन सह सम्बन्धं पुनः स्थापितमिति योगाय वयं बहुवारं योगव्यवस्था श्रुतवन्तः। योगव्यवस्था भगवद्गीताना अनुमोदिता। भगवद्गीतायां तु योगव्यवस्था शुद्ध्यर्थं विशेषेण भवति। उद्देश्यं त्रिविधम् अस्ति: इन्द्रियाणां नियन्त्रणं, क्रियाकलाप शुद्धि, परस्पर संबंधे कृष्णेन सह आत्मनः सम्बद्धता च। ब्रह्म त्रिधा साक्षात्कृतं भवति: वैयक्तिक ब्रह्म, स्थानीय परमात्मा, परमात्मा, अन्ते भगवान भगवान च। अंतिम विश्लेषणे परम ब्रह्म व्यक्ति। युगपत् सह सर्वेषां प्राणिनां हृदेषु सर्वप्रमाणुनाम् अन्तः च सर्वव्यापी परमात्मा ब्रह्मज्योतिराध्यात्मिक प्रकाशस्य तेजः वापि। भगवान श्री कृष्णाय परमात्मत्वेन सर्वैश्वर्यपूर्णाय, तत्सह कालान्तु सर्वत्यागपूर्णे। द्रव्यलोके वयं पश्यामः यत् यस्य बहु ऐश्वर्यं तस्य त्यक्तुं बहु प्रवृत्ता न भवति, परन्तु कृष्णः एवं नास्ति। सर्वं परित्यागं कर्तुं शक्नोति, आत्मानं च पूर्णः तिष्ठति। यदा वयं सद्गुरुस्य अधीनं भगवद्गीता पठामः, अध्ययनं वा कुर्मः, तदा अस्माभिः न चिन्तनीयं यत् गुरुः स्वं तं प्रस्तुतं करोति, न स वदति। स केवलं यन्त्रम् एव अस्ति। वास्तविकः वक्ता भगवान् यः बहिश्च स। भगवद्गीतायां षष्ठेऽध्याये तस्य युगव्यवस्था प्रवचनारम्भे श्रीकृष्णे असक्तः कार्यफले सक्तः यथा बाध्यं कार्यं करोति सः सन्न्यासक्रमे सच्चो मीमांसकः, न तु अग्निः प्रज्वाल्य न कर्म न करोति इति। बीजी 6.1। सर्वे कार्यं कुर्वन्ति, किञ्चित् परिणामम् अपेक्षन्ते च। कश्चित् पृच्छति यत् यदि न परिणामः अपेक्षितः तर्हि कार्यस्य के प्रयोजनम्। श्रमिकेन सर्वदा पारिश्रमिकं वेतनं वा आगृहीतं भवति। किन्तु अत्र कृष्णः सूचयति यत् कर्तव्यभावना एव कार्यं कर्तुं शक्यते, न तु स्वकर्मफलम् अपेक्षितम्। यदि एवं कार्यं करोति तर्हि स वस्तुतः सन्न्यासी एव। सः जीवनस्य त्यागक्रमे अस्ति। वैदिक संस्कृत्यानुसारं ब्रह्मचारी, गृहस्थ, वानप्रस्थ, सन्न्यासः च चत्वारः चरणाः सन्ति। ब्रह्मचारी आध्यात्मिक बोध प्रशिक्षणनिष्ठं छात्र जीवनम् अस्ति। गृहस्थ जीवनं विवाहित गृहस्थ जीवनम्। अत्र प्रायः 50 वयप्राप्ते वानप्रस्थक्रमं गृह्णीयात्, अर्थात् सः स्वगृहं बालकं च त्यक्त्वा स्वपत्न्या सह तीर्थयात्रां करोति। अन्ते सः भार्याम् अपत्यों च त्यक्त्वा कृष्णचैतन्यस्य संवर्धनार्थम् एकाकी तिष्ठति। तत्पदं च सन्न्यासः इति। सन्न्यासः जीवनक्रमः इति उच्यते। तथापि कृष्णेन सन्न्यास्य वैराग्यं न सर्वमिति सूचयति। तत्रिक्तं किञ्चित् कर्तव्यं भवितुमर्हति। तर्हि सन्न्यासी कुटुम्बं परित्यागं कृत्वा न पुनः। तस्य कर्तव्यम् अत्यन्तमुत्तरदायी अस्ति, कृष्णाय कार्यं कर्तुम् इति। अपि च जीवनस्य सर्वेषु चरणेषु सर्वेषां कृते एतदेव वास्तविकं कर्तव्यम्। सर्वेषां जीवने द्वौ कर्तव्यौ स्तः, एकः मायायाः सेवा, अपरः वास्तविकतायाः सेवा। यथार्थं सेवते सन्न्यासी यथार्थः, माया सेवते च माया मोहितः। सः तु सर्वेषु परिस्थितिषु सेवां कर्तुं बाध्यः इति अवगन्तुं भवति। मायां वा यथार्थं वा सेवते। जीवस्य संवैधानिकं स्थानं हृदयत्वं न तु स्वामित्वम्।
स्वामी इति मन्यते, किन्तु स वस्तुतः भृतः एव। यदा कस्यचित् कुटुम्बं भवति तदा स स्वपत्न्याः, स्वसन्ततिना वा स्वगृहव्यापारादीना वा स्वामी इति मन्यते, किन्तु तत् सर्वं मिथ्या। एकः वस्तुतः भार्यायाः, पुत्रस्य, व्यापारस्य च सेवकः, राष्ट्रपतिः देशस्य स्वामी इति गण्यते, परन्तु वस्तुतः सः देशस्य सेवकः एव। अस्माकं स्थितिः सर्वदा सेवकत्वेन भवति, भ्रमस्य सेवकत्वेन वा ईश्वरस्य सेवकत्वेन वा। यदि तु भ्रमस्य सेवकाः तिष्ठामः तर्हि अस्माकं जीवनं व्यर्थं भवति। अवश्यं सर्वे चिन्तयन्ति यत् सः सेवकः नास्ति, सः केवलं स्वस्य कृते एव कार्यं करोति इति। यद्यपि तस्य श्रमस्य फलं क्षणिकं माया च भवति, तथापि ते तं मायासेवकं स्वेन्द्रियसेवकं वा भवितुं बाध्यन्ते। यदा तु पारमार्थिकेन्द्रियाणि जागृत्वा वस्तुतः ज्ञाने स्थितः भवति तदा सः तदा वास्तवस्य सेवकः भवति। ज्ञानमञ्चमागत्य सर्वप्रस्थितौ सः भृतः इति अवगच्छति, तस्य स्वामित्वं न सम्भवति। तस्मात् सः भ्रमस्य स्थाने वास्तविकतायाः सेवां कुर्वन् बहुश्रेष्ठः अस्ति। यदा एतत् अवत्पन् भवति तदा सः वास्तविकज्ञानस्य मञ्चं प्राप्नोति। सन्न्यासेन जीवनक्रमेणास्मिन् मञ्चमात्मन् निर्दिशामः। सन्न्यासः साक्षात्कारस्य प्रश्नः, न तु सामाजिकस्थितिः। कृष्णचेतनत्वं कृष्णकारणसेवा च सर्वेषां कर्तव्यम्। तत्त्वतः ज्ञात्वा महात्मा महात्मा वा भवति। भगवद्गीतायां कृष्णः कथयति यत् बहुजन्मानन्तरं यदा वास्तविकज्ञानमञ्चमागत्य मम समर्पयति इति। किमर्थमिदं? वासुदेवः सर्वमिति। वासुदेवः कृष्णः सर्वः इति विज्ञायते ज्ञानी। तथापि कृष्णः कथयति यत् एतादृशः महान् आत्मा दुर्लभः एव भवति। किमर्थमिदं? यदि बुद्धिमान् जनः जीवनस्य परमं लक्ष्यं कृष्णाय समर्पणम् इति अवगन्तुम् आगच्छति तर्हि सः किमर्थं सङ्कोचं कुर्यात्? किमर्थं न सदा समर्पणं कर्तव्यम्? एतावता जन्माना प्रतीक्षया के प्रयोजनं? तत्समर्पणं प्राप्य सन्यासी भवति। कृष्णाय कदापि कस्यचित् समर्पणं कर्तुं न बाध्यते। समर्पणं प्रेमस्य परिणामः, पारलौकिकप्रेमस्य। यत्र बलं यत्र च स्वतन्त्रता नास्ति तत्र प्रेम न भवितुमर्हति। माता यदा बालकं प्रेम करोति तदा सा तत्कर्तुं न बाध्यते, न च सा किमपि वेतनं वा पारिश्रमिकं वा अपेक्षा करोति। तथैव वयं परमेश्वरेण तावता प्रकारेण प्रेम कर्तुं शक्नुमः। तं स्वामित्वेन, मित्रत्वेन, बालत्वेन वा पतित्वेन वा प्रेम कर्तुं शक्नुमः। पञ्चमूलभूताः रसाः अथवा सम्बन्धाः सन्ति, येषु वयम् ईश्वरेण सह शाश्वतरूपेण सम्बद्धाः स्मः। यदा वयं वस्तुतः ज्ञानस्य मुक्ताः भवेम तदा भगवता सह अस्माकं सम्बन्धः रसविशेषः अस्ति इति अवगन्तुं शक्नुमः। समञ्चः स्वरूपसिद्धिरित्यर्थः। सर्वेषां भगवता सह शाश्वतः सम्बन्धः भवति, यथा स्वामिसेवकत्वेन, मित्रमित्रत्वेन, मातापितृत्वेन, पतिपत्नीत्वेन, कान्तप्रियत्वेन वा। एते सम्बन्धाः नित्यं वर्तन्ते। आध्यात्मिक साक्षात्कारस्य समग्र प्रक्रिया योगस्य वास्तविक सिद्धिः च अस्य सम्बन्धस्य अस्माकं चेतनायाः पुनरुत्थानम् अस्ति। सम्प्रति भगवता सह अस्माकं सम्बन्धः विकृतरूपेण अस्मिन् जगति प्रतिबिम्बितः अस्ति। भौतिकलोके स्वामिसेवकयोः सम्बन्धः धनेन वा बलेन वा शोषणेन वा भवति। प्रेमात् सेवायात् प्रश्नः नास्ति। विकृतप्रतिबिम्बितः स्वामिसेवकयोः सम्बन्धः तावत् कालं यावदेव स्वामिभृत्यस्य दातुम् अर्हति। देयता स्थगितमात्रेण सम्बन्धः अपि निवर्ते। तथा भौतिकलोके मित्रसम्बन्धो भवेत्, किन्तु स्वल्पविमर्शमात्रेण मैत्री भग्नं भवति, मित्रं च शत्रुः भवति। पुत्रस्य मातापितृणा च मतभेदे पुत्रः गृहात् निर्गत्य सम्बन्धः विच्छिन्नः भवति। पतिपत्न्याः अपि तथैव। किञ्चित् मतभेदे तलाकः च भवति। न कश्चित् संसारे सम्बन्धः वास्तविकः शाश्वतः वा।
एते क्षणिक सम्बन्धाः भगवता से अस्माकं तस्य नित्यसम्बन्धस्य विकृतप्रतिबिम्बाः विद्धि अस्माभिः सर्वदा स्मर्तव्यम्। काचस्य वस्तुनः प्रतिबिम्बः वास्तविकः नास्ति इति अस्माकम् अनुभवः अस्ति। यथार्थं दृश्यते, परन्तु यदा वयं तत् स्पर्शं कर्तुं गच्छामः तदा वयं पश्यामः यत् केवलं काचः अस्ति। अस्माभिः अवश्यमेव अवगन्तव्यं यत् मित्र, माता पितृ, बालकः, स्वामी, सेवकः, पति, पत्नी वा प्रेमी वा इति एते सम्बन्धाः केवलं ईश्वरेण सह अस्माकं तस्य सम्बन्धस्य प्रतिबिम्बाः एव सन्ति। यदा वयमस्मिन् अवगमनमञ्चे आगच्छामः तदा वयं ज्ञाने सिद्धाः भवेम। यदा तत् ज्ञानं नागच्छति तदा वयं कृष्णस्य सेवकाः स्मः। तस्य स अस्माकं शाश्वतः प्रेमसम्बन्धः अस्ति इति अवगन्तुमर्हामः। अस्मिन् प्रेमसम्बन्धे पारिश्रमिकस्य प्रश्नः नास्ति, परन्तु अवश्यं पारिश्रमिकं तत्रैव अस्ति। सेवाप्रदानद्वारा अत्र यत् किमपि अर्जयामः तस्मात् अपि तत् बहु अधिकम् अस्ति। श्रीकृष्णस्य पारिश्रमिकस्य सीमा नास्ति। अस्मिन् सन्दर्भे बलिमहाराजस्य कथा अस्ति। यः बहु गृहान् जितवान्। स्वर्गवासिनः त्राणार्थं परमं प्रार्थितवन्तः यतः ते राक्षसराजेन बलिमहाराजेन जिताः आसन्। तेषां याचना श्रुत्वा श्रीकृष्णः वामन ब्राह्मण बालकस्य आकारं गृहीत्वा बलिमहाराजं समीपं गतः। मम नृप, अहं भवतः किमपि इच्छेयम्। त्वं महाराजः ब्राह्मणानादाने प्रख्यातोऽसि, तस्मात् दास्यसि किञ्चित्। बलिमहाराज उवाच यदिष्टं ते दास्यामि। अहं केवलम् इच्छामि यत् या भूमिः अहं त्रीणि पदानि आच्छादितुं शक्नोमि इति बालकः अवगत। अहो तथैव किं? राजा प्रत्युवाच। एतादृशेन च भूमिखण्डनं के करिष्यसि? यद्यपि लघु स्यात् तथापि मम पर्याप्तं भविष्यति इति बालकः स्मितं कृतवान्। बलिमहाराजः अङ्गीकृतवान्। बालकवामनः पदद्वयं कृत्वा सर्वं जगत् आवृतवान्। ततः स बलिमहाराजं पृष्टवान् यत् सः कुत्र तृतीयं पदं गमिष्यति इति। ततः परं भगवतः अनुग्रहेण दर्शयति इति अवगत्य बलिमहाराजः प्रत्युवाच, प्रिय भगवन्, इदानीं सर्वं नष्टम्। मम मनः सम्पत्तिः नास्ति, परन्तु मम शिरः अस्ति एव। त्वं तत्र दयालुतया पदानि स्थापयिष्यसि। श्रीकृष्णः तदा बलिमहाराजेन बहु प्रसन्नः अपृच्छत्, किं मम इच्छसि इति? कदाचिदपेक्षितं त्वत्तु मया इति बलिमहाराजः। किन्तु त्वया मम किमपि इष्टम् इति अवगच्छामि। अधुना मया भवतः सर्वं प्रदत्तमिति। आमिति भगवान् अवदत्, किन्तु मम पार्श्वात् मम किमपि भवतः कृते अस्ति। अहं तव न्यायालये आदेशवाहकः भृतः सदा तिष्ठामीति। एवं बलिमहाराजस्य द्वारपालोऽभवत्। तत् तस्य पुनरागमनम्। यदि वयं भगवते किमपि समर्पयामः तर्हि तत् कोटिगुणं प्रतिवर्ते, परन्तु अस्माभिः तत् अपेक्षितं न कर्तव्यम्। भृत्यस्य सेवा प्रति प्रत्यागन्तुं सदा उत्सुकः प्रभुः। भगवतः सेवा तत्त्वतः स्वकर्तव्यमिति यः मन्यते सः ज्ञानसिद्धः योगसिद्धिं च प्राप्तवान्। अष्टयोगस्य सिद्धि है तः योग सिद्धि प्रति जीवस्य प्रत्यय योगिना भक्तानां वा कुले जन्म हेतुवरमिति तथ्यम्। यतः तादृशजन्मेकं विशेषं प्रेरयति। यदा तु योगी सर्वदूषणः प्रक्षालितः सन् अग्रे प्रवृत्तेः निश्चल प्रयत्नेन प्रवर्तेत तदा अन्ते बहुभास जन्मानन्तरं परमं लक्ष्यं प्राप्नोति इति। बीजी 6.45। यदा अन्ते सर्वदूषणेभ्यः मुक्तः भवति तदा सहयोगतन्त्रस्य परमासिद्धिं प्राप्नोति। कृष्ण चैतन्यम्। कृष्णे अवशोषणं सम्यक् चरणं यथा कृष्णः पुष्टति बहुजन्म मृत्यु पश्चात् तत्त्वतः ज्ञाने स्थितः मा सर्वकारणानां सर्वस्य च कारणं ज्ञात्वा प्रपद्येत। एतादृशः महान् आत्मा अतीव दुर्लभः इति। बीजी 7.19। एवं पुण्यकर्म निष्पादनेन बहुना पुण्यात् परं यदा मायाद्वन्द्वजन्यः सर्वदूषणात् विमुक्तो भवति तदा भगवतः पारमार्थिक सेवाया प्रवर्ते। श्रीकृष्ण अस्मिन् विषये स्वस्य प्रवचनमेवं समापनं करोति। सर्वयोगेषु च यः सदा मयि श्रद्धया तिष्ठति पारमार्थिक प्रेम सेवाया मां भजन्
तस्य मया सहयोगी संकल्पमय सर्वोच्चैति भा 6.472। अतः सर्वेषा योगाना पराकाष्ठा भक्तियोगी कृष्ण भक्ति प्रदानमिति निष्पद्यते। वस्तुतः भगवद्गीताया परिभाष्यता सर्वे योगाः अस्मिन् टिप्पण्या समाप्ताः यतः कृष्णाय सर्वेषां योगतन्त्राणां परमं गन्तव्यं भवति। कर्मयोगस्य आरम्भात् भक्तियोगस्य अन्त्यपर्यन्तम् आत्मसाक्षात्कारस्य दीर्घः मार्गः अस्ति। कर्मयोगः फलरहितस्य मार्गस्य आरम्भः अस्ति। यदा कर्मयोगः ज्ञानवैराग्यवृद्धो भवति तदा मञ्चः ज्ञानयोगः वा उच्यते। यदा ज्ञानयोगः परमात्मनः ध्यानं भिन्न भिन्न शारीरिक प्रक्रियाभिः वर्धते मनः च तस्मिन् भवति तदा अष्टाङ्गयोगः इति उच्यते। यदा च अष्टाङ्गयोगम् अतिक्रम्य श्रीकृष्णं पूजितुम् आगच्छति तदा स भक्तियोगः पराकाष्ठा इति उच्यते। वस्तुतः भक्तियोगः परमं लक्ष्यं भवति, परन्तु भक्तियोगस्य सूक्ष्म विश्लेषणार्थम् अन्य प्रक्रियाः अवगन्तुं भवति। प्रगतिशीलः योगी तेन सत्यमार्गे नित्यसौभागे यः कस्मिंश्चित् बिन्दुविशेषे लभ्यते अग्रे प्रगतिः न करोति सः तेन नाम विशेषेणुच्यते कर्मयोगी, ज्ञानयोगी, ध्यानयोगी, राजयोगी, हठयोगी इत्यादि। यदि तु सौभाग्यं भक्तियोगस्य कृष्णचेतनायाः बिन्दौ आगच्छन्तु अन्यान् सर्वान् योगतन्त्रान् अतिक्रान्तवान् इति ज्ञेयम्। कृष्ण चेतना इव योग श्रृंखलाया अंतिमः कड्डे यह कड्डे हस्मान् परम पुरुषेण श्रीकृष्णेन सह बध्नाति। एतत् अन्तिमं कड्डे विना श्रृंखला व्यावहारिक रूपेण व्यर्था भवति। ये युग प्रक्रिया सिद्धौ यथार्थतया रुचि लभन्ते ते सदा हरे कृष्ण जपं कृत्वा भगवद्गीता अवगत्य कृष्ण चेतनार्थम् अस्य समाजस्य माध्यमेन कृष्णस्य सेवा कृत्वा कृष्ण चैतन्यं गृह्णीयुः तेन अन्यान् सर्वान् तन्त्रान् अतिक्रम्य परमं लक्ष्यं प्राप्नुयुः। सर्वेषां योगस्य कृष्णस्य प्रेम